शरदिंदु सुंदर रुचि चेतसी सान गिराम देवी अपहृत्य तम संततम अर्थान खेलान प्रकाशयत महदिदं प्रमोद स्थानम यत व्यासश्री परिवार पक्षतः अंतर्जाल माध्यमेन सतदीप ज्ञानमाला ज्ञान सतदीप ज्ञान व्याख्यम व्याख्यानमालायाः आयोजनं क्रियते इदानीं पूर्णाहुति समीपे वयं भवामः कार्यक्रमः बहु तीव्र वेगेन चलति बहवः विद्वांसः अत्र योजिताः भवन्ति बहूनां व्याख्यानानि समाप्तानि इदानीं सप्तनवतितमं व्याख्यानं भविष्यति अत्र विराजन्ते सिसोडिया तत्र शिक्षा शास्त्र विभागस्य आचार्याः अन्ये सर्वेपि तत्र भागग्राहिणः आचार्याः अस्माकं गुरवः मार्गदर्शकाः आचार्याः हरेकृष्ण सत्पति महोदयः प्रमोद चंद्र मिश्र महाभागः डॉक्टर बुद्धेश्वर षडंगी महोदयः संयोजनं कुर्वन्ति अन्येपि बहवः विद्वांसः अत्र सन्ति अत्र कार्यक्रमस्य आरम्भे मंगलाचरणं कर्तुं अहं दुर्गाचरण रथ महाभागेभ्यः निवेदयामि। श्री गुरुभ्यो नमः हरिः ओम। आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी यतामाराष्ट्रे राजन्यः शूरिषव्यो दिव्याधीमहारथो जायताम् दोग्ध्रीधेनर्वोढानाशुःसप्तः पुरन्धर्योषा जिष्णुरवशिष्टाः सभेयो युवास्य यजमानस्य वीरोजायताम् निकामे निकामे नः पर्जन्यो वर्षतु फलोवत्यो न ओषोधयः पत्स्यन्ताम् योगक्षेमो नः कल्पताम् हरिः ओम। धन्यवादाः रथ महाभागाः इदानीम् अस्माकं गुरवः आचार्याः डॉक्टर प्रोफेसर प्रमोद चंद्र मिश्र महाभागाः समेषां स्वागतं विधास्यन्ति अहं निवेदयामि तेभ्यः स्ववाक्कुसुमैः कार्यक्रमं सफलयन्तु इति। चतुर्मुख मुखं भोज वनहंस वधुर्म मानसे राजतं नित्यं सर्वशुक्ला सरस्वती धर्म वंदनीयः कार्यक्रमस्य अध्यक्षः भाग्नि प्रवराः आचार्याः हरे कृष्ण सत्पथि महोदयः उपस्थिताः सर्वे विद्वत् प्रवराः सर्वेषाम् अस्माकं कश्चन महोत्सवः प्रति रविवासरं परिपाल्यते व्यासश्री परिवार पक्षतः प्रति रविवासरं यदा चतुर्थं वादनं भवति आपराह्निकं तदा सर्वेषां विदुषां मनसि कश्चित् अपूर्वः भावविशेषः नरीनृत्यति। सप्तनवतितमं इदं व्याख्यानं अद्य प्रवर्तते अत्र सर्वेषां सुस्वागतं विधातुं प्रवृत्तोयं जनः आदौ अस्माकं वन्दनीयानां अध्यक्षपादानां आचार्य हरे कृष्ण सत्पथि महोदयानां स्वागतं सुस्वागतं व्याहरामः। जानन्ति भवन्तः एवं भूता अद्भुता प्रतिभा यत्र वयं पश्यामः बुद्धेः प्रज्ञायाः प्रतिभायाश्च एकत्र सम्मेलनं वर्तते। बुद्धिप्रज्ञा प्रतिभानां मूर्तिमद् विग्रहाश्च जे स्वागतं स्वागतं तेषां श्रीहरे कृष्ण धीमतां। बुद्धेः प्रज्ञायाः प्रतिभायाश्च का बुद्धिः बुद्धिस्तात्कालिकी ज्ञेया तात्कालिकी जा प्रतिभा उदेति सा बुद्धिः
एते सन्ति वयम् प्रति सभास्थलं पश्यामः यदा जः कोऽपि वक्ता आयाति तद्विषये एवं भूतां तात्कालिकीं वाणीं उद्गिरन्ति यत् श्रुत्वा वयं विमुग्धा भवामः। यदा भागीरथी नन्दमहोदयः आगतः तदा झटित्येव आचार्यः उक्तवन्तः भागीरथी निर्झरशीकराणां कालिदासी अवचनम्। एवं अनेकेषु स्थलेषु भवन्तः सर्वे पश्यन्ति, किं वा अधिकं कथयिष्यामि यथा बुद्धेः। तात्कालिकस्थितेः परिसंख्यानं पर्यालोचनं एते कुर्वन्ति, तथा प्रज्ञाबलेन प्रज्ञात्रैलोक्यगोचरा एतेषां वाणीषु वयम् अनुभवामः कथं सर्वे विषयाः आकलिताः संकलिताः सन्ति। तदनन्तरं प्रतिभा प्रज्ञा नवनवोन्मेषशालिनी प्रतिभामता नवनव उन्मेषशालिनी प्रतिभा एतेषां यथा अस्ति तथा नान्येषु वयं विलोकयामः इत्यभ्यन्तरे कश्चित् महान् कार्यक्रमः संघटितः यत्र विश्वविख्यातस्य साधुप्रवरस्य आश्रमे अयं कार्यक्रमः संघटितः। जानन्ति भवन्तः विवेकानन्दस्वामिनः विश्वविश्रुताः वाग्मीप्रवराः, तदनन्तरं तेषां गुरवः रामकृष्ण, पुनः परमहंस रामकृष्ण परमहंस महोदयाः, तेषां गुरवः के? तेषां गुरवः भवन्ति दिगंबर परमहंसाः। एवं भूतानां रामकृष्ण परमहंस महोदयानां जे गुरवः दिगंबर परमहंसाः, ते देहत्यागम अकुर्वन् अस्माकं पुरी नगरे श्रीक्षेत्रे षष्ट्यधिक एकोनविंश शतमिते ख्रीष्टीय संवत्सरे तेषां आश्रमः वर्तते, निकटेव तेषां अद्वैताश्रमे काचित् अपूर्वा सभा आयोजिता, यत्र अस्माकं राज्यस्य वन्दनीयाः राज्यपाल महोदयाः प्रोफेसर गणेशलाल महोदयः उपस्थितः। तत्र केतावत् दास्यन्ति तत्कालिकम् आध्यात्मिकं सांस्कृतिकं च अभिनवं भाषणम् अस्माकम् अध्यक्ष प्रवरस्न शतपथि महोदयः तत्रैव संगताः आसन्। वयं विलोकयामः एवं भूताः परम प्रतिभावन्तः विद्वांसः अस्माकम् अध्यक्षतां कुर्वन्ति अस्मिन्नपि कार्यक्रमे इति अहो भाग्यम् अस्माकम्। अतः तेषां वयं स्वागतं कुर्मः बुद्धिप्रज्ञाप्रतिभानां मूर्तिमद्विग्रहाश्चे स्वागतं स्वागतं तेषां श्रीहरे कृष्णधीमता। जानन्ति भवन्तः अद्य सप्तनवतितमे व्याख्याने विषयः वर्तते आलोचनार्थं शिक्षणसम्प्रत्ययः उद्देश्यानि च आलोचयिष्यन्ति आचार्याः देवदत्तसरोडे महोदयाः, केन्द्रीयसंस्कृतविश्वविद्यालयस्य सदाशिवपरिसरस्य आचार्याः। तेषां वयं स्वागतं कुर्मः अस्मिन् सम्मेलने। श्रीमतां देवदत्तानां शिक्षाशास्त्रविदांसतां सादरं स्वागतं कुर्वे शिक्षणोद्देश्यवर्णने। सम्प्रति श्रीमद्भिश्रुतं समग्रभारतवर्षस्य प्रसिद्धाः आचार्याः पूर्वतनकुलपतयः कुलपतयः विद्वांसः अध्यापकाः गवेषकाः छात्राः परीक्षार्थिनः सर्वे अत्र सम्मिलिताः सन्ति, अतः सर्वेषां स्वागतं विधीयते। उपस्थितानां बुधशेखराणां
विद्याधराणां महिमान्वितानां सुस्वागतं स्वागतमात्र पूर्वे मुहुर्मुहुर्व्यास सभांगणेस्मिन् सर्वेषां स्वागतं कृतं परन्तु केचित् अवशिष्टाः केते न अस्माकं अस्य कार्यक्रमस्य जे मूलतः आयोजकाः संयोजकाः जानन्ति भवन्तः योजकाः दुर्लभाः लोके अमन्त्रमक्षरं नास्ति नास्ति मूलम् अनौषधम् अयोग्यः पुरुषो नास्ति किन्तु योजकस्तत्र दुर्लभः अस्माकं योजकाः कार्यक्रमस्य संयोजकाः बुद्धेश्वर षडङ्गिनः प्रतिक्षणं जे चिन्तयन्ति एवं भूतः कार्यक्रमः ईदृशी महती प्रतिज्ञा कथं पूर्णा स्यात् कथं सफला स्यात् तदर्थं व्यासदेवस्य आशीर्वादः तै अवाप्तः इति अस्माकं अध्यक्षवर्यैः पूर्वमुक्तम् अस्माभिः सर्वैश्च पर्यालोचितम् अतः तेषां स्वागतं कथं न कर्तव्यं पुनश्च जे संयोजकाः सन्ति श्रीमन्तः सोमनाथदासशर्माणः पुनश्च जे धन्यवादार्पणं कुर्वन्ति जे च विविधेषु कार्यक्रमेषु संलग्नाः सन्ति तेषां नामानि वयं न जानीमः अतः न उद्घोषयामः किन्तु ते संलग्नाः सन्ति नो चेत् एवं भूतः समग्रभारतवर्षस्य सर्वेषां विदुषां समवायेन सङ्घटितः कार्यक्रमः कदापि सफलः न स्यात् अतः सञ्चालकानां च सुयोजकानां कार्यक्रमेऽस्मिन् नियतं रतानां श्रीदेववाणी वरसेवकानां सुस्वागतं स्वागतमत्र सस्वत् सर्वेषां स्वागतं सुस्वागतं व्याहृत्य विरमामि भाषणात् जयतु भारतं जयतु संस्कृतम्। धन्यवादाः आचार्याः सर्वदा भवतां स्वागतवचनेन एव कार्यक्रमस्य अयम् आरम्भः भवति मधुरेण कार्यक्रमस्य आरम्भः सुस्वागतवचो वचोभिः क्रियते भवद्भिः अतः भवन्तः अपि स्वागतयोग्याः कार्यक्रमेऽस्मिन् भवतामपि पुनः पुनः स्वागतं विधीयते। इदानीम् अस्माकं ये मार्गदर्शकाः गुरवः आचार्याः हरे कृष्ण तत्पति महाभागाः वर्तन्ते तेभ्यः अनुरुन्धे यत् ते अस्माकं कृते अनुग्रहवचनवचांसि उक्त्वा अनुग्रहणं कृतार्थयन्तु इति आचार्याः निवेद्यन्ते। आचार्याः हरेकृष्णसप्तमहाभागाः अनुग्रहवचोभिः अस्मान् कृतार्थयन्तु इति निवेदयामि। धन्यवादाः नमस्काराः उपस्थितानां विदुषां समेषां बुद्धेश्वराणां महिमान्वितानां प्रवीणानां तरुणानां सर्वेषां स्वागतविनिवेदनपुरस्सरं सम्प्रति अस्माकं ये प्रमुखाः आचार्याः अत्र विद्यन्ते अहं कथयिष्यामि ते अस्माकं प्रमुखस्वामिनः भवन्ति प्रमोदचन्द्रमिश्रमहोदयः तेषामपि अभिनन्दनम् अभिवादनम् अहं करोमि। अत्र अस्माकं बहवः सहृदयाः सुहृदाः संयुक्ताः सन्ति अध्यापकाः अध्यापिकाः छात्राः अनुसन्धातारः कुलपतयः पूर्वकुलपतयः भाविकुलपतयः सर्वे अत्र विद्यमानाः सन्ति सर्वेषां कृते अस्माकम् अभिवादनम् अभिनन्दनम्। भवन्तः सर्वे जानन्ति अयं यः मासः प्रचलति सम्प्रति मे मासः अस्माकं व्यासत्रिपरिवारस्य कृते अतीव गुरुत्वपूर्णः समयः भवति कुतः अस्मिन्नेव मासे अस्माकं पूर्णाहुतियज्ञः सम्पादितः भविष्यति 29th दिनाङ्के 31st दिनाङ्के एव पूर्णाहुतियज्ञः तस्मिन् दिवसे अस्मिन् मासे एव शततमव्याख्यानानां
शतम व्याख्यानानां परिपूर्ति ही अस्मिन्नेव माते प्रति महान आनंदः भवति। अतः अस्माकं व्याख्यानमालायाः अन्तिमावसरे यः विषयः अस्माभिः निर्वाचितः जम विषयम् आधारीकृत्य अस्माकम् आधारपुरुषाः एव स्वकीयम् अभिभाषणम् उपस्थापयन्ति सोपि विषयः अतीव महत्वपूर्णः। अनुसंधान पद्धति, शिक्षण पद्धति, प्रशिक्षण पद्धति, अस्माकं परिवेशण पद्धति, कालिदासेन उक्तं यत् द्वयमेव अस्माकं कृते वस्तु द्वयमेव गुरुत्वपूर्णं भवति। तत्र आश्लिष्ट कदाचित् अंतर्निहिता प्रज्ञा सापि अस्माकं कृते गुरुत्वपूर्णा, पुनः परिवेशन शैली अपि अस्माकं कृते गुरुत्वपूर्णा भवति। किन्तु कथम उभयोः ऐक्यम् अस्माभिः सम्पादयितुं शक्यते? यत् किमपि ज्ञानम् अस्माकम् अन्तर्निहितं विद्यते तस्य ज्ञानस्य परिप्रकाशनार्थं परिवेशनार्थं यत् कौशलम् आवश्यकं तस्य कौशलस्य माध्यमेन अपि अन्तर्निहित ज्ञानस्य परिवेशनम् यस्योभयं साधु शिक्षकाणां दुरि प्रतिष्ठापयितव्य एव, अर्थात् उभयमेव अस्माकं कृते आवश्यकं भवति। व्यासस्त्री परिवार पक्षतः तदेव क्रियते, सर्वेषां सविधे अन्तर्निहितं ज्ञानं विद्यते, प्रतिभा विद्यते, शक्तिः विद्यते, बुद्धिः विद्यते, किन्तु तस्याः प्रतिभायाः प्रकाशनार्थं काचन वेदिका आवश्यकी भवति। सा वेदिका व्यासस्त्री परिवार पक्षतः एव समायोजिता, शतं व्याख्यानानां परिसमापनं भवति सम्प्रति, पुनः विशिष्टेषु अपि अवसरेषु अन्येषां व्याख्यानानाम् अपि आयोजनं कृतं करिष्यते च। एतेन आधारपुरुषाणां न केवलम् आधारपुरुषाणाम् अपि तु श्रोतॄणामपि महान् उपकारः भवति। ये अनुसन्धातारः नेट् इत्यादि परीक्षामेव प्रददति, ये वा प्रवीणाः अध्यापिकाः तरुणाः अध्यापकाः प्रशिक्षणकौशलमेव ज्ञातुम् इच्छन्ति, ये तु अनुसन्धानं तु जीवनव्यापिनी प्रक्रिया भवति, शिक्षा अपि जीवनव्यापिनी प्रक्रिया भवति। अतः शिक्षादानपद्धतिः एका जीवनव्यापिनी प्रक्रिया, आजीवनं तत् कौशलमेव अस्माभिः कौशलं, क्रमशः तस्य कौशलस्य अनुसन्धानस्य कौशलस्य अपि नवीकरणम्, प्रशिक्षणस्य शिक्षादानस्य कौशलमपि अस्माभिः नवीकरणं कर्तव्यम्। पदच्छेदः पदार्थोक्तिः विग्रह वाक्यरचना आक्षेपश्च समाधानं व्याख्यानं षड्विधं स्मृतम् इति अस्माभिः ज्ञायते, पारम्परिकीं रीतिम् आधारीकृत्य अस्माभिः पठ्यते, पाठ्यते, अध्याप्यते, कदाचित् अनुसन्धानमपि क्रियते, किन्तु तेन सार्धं समयानुसारं स्थानम् आधारीकृत्य, कालम् आधारीकृत्य, पात्रम् आधारीकृत्य अस्माभिः अपि कौशलस्य वा पद्धतेः नवीकरणम् अस्माभिः कर्तव्यम्। तद्विषये अद्य ये आधारपुरुषारूपेण आधारपुरुषरूपेण अस्माकं सविधे विराजमानाः भवन्ति ते भवन्ति देवदत्तसरोडे महोदयाः। यदा यज्ञस्य पूर्णाहुतिः भवति वा पूर्णाहुतिः समीपवर्तिनी भवति, यज्ञः सर्वदा देवानां सन्तुष्ट्यर्थं देवीनां सन्तुष्ट्यर्थं यज्ञाः अनुष्ठीयन्ते। अयं ज्ञानयज्ञः भगवत्याः सरस्वत्याः प्रीतये एव अस्माभिः आयोजितः अनुष्ठीयते, पूर्णाहुतिः अपि भविष्यति। देवाः यथा पूर्वं यथा देशां यथा भागं देवाः ते एव ग्रहीष्यन्ति तस्मिन् समये। अतः ततः पूर्वं पूर्णाहुतेः पूर्वं प्रागेव देवाः किं कुर्वन्ति? तेषां दूतानेव प्रेषयन्ति यत् भवन्तः गच्छन्तु यज्ञस्थलं प्रति, तत्र सर्वं पश्यन्तु यथा किं भविष्यति। न पूर्णाहुतिः अतीव आनन्देन सानन्दमेव
पूर्णाहुतिः भविष्यति देवाभागं यथा पूर्वे संजानाना उपासते यथा यथा यस्य देवस्य जह भागः सः भागः तस्मै कृते प्रदास्य तस्य कृते प्रदास्यते। अतः एतदर्थं देवताः पूर्णाहुतेः प्राक् दूतान् प्रेषयन्ति। तदर्थं एकोनत्रिंशत् दिनांकात् प्राक् संप्रति केवलं देवदूताः एव आगमिष्यन्ति अस्माकं कृते भाषण प्रदानार्थं सुपरविजन कर्तुं। तादृशः देवदत्तः भवति देवदत्तः सरोडे महोदयः। सः देवेन एव प्रदत्तः, देवस्य दूतरूपेण आगतः देवदत्तः। अतः सः अद्य अस्माकं पूर्णाहुति विषये पूर्णाहुति प्रसंगे यत् आयोजनं भवति तस्य आयोजनस्य निरीक्षणं कृत्वा स्वकीयं पर्यवेक्षणं हिज ओन ऑब्जर्वेशन प्रदास्यन्ति, येन अस्माकं शिक्षादानस्य कृते अनुसंधान प्रक्रियायाः कृते यत् कौशलम् अस्माभिः अधिगतं तस्य कौशलस्य नवीकरणं कर्तुं वयं समर्थाः भविष्यामः। सर्वदा वयं अहमेव कथयामि, अनुसंधातृभ्यः एव निवेदयामि, शिक्षकेभ्यः अपि निवेदयामि, यत् किमपि कौशलं भवतु शिक्षादानस्य कौशलं भवताम् उपरि एव निर्भरं करोति। भवन्तः एव कौशलकाराः शिक्षादानस्य वा अनुसंधानस्य भवन्ति। यू आर दि मैरिनर ऑफ योर ओन बोट, यू आर दि पायलट ऑफ योर ओन प्लेन, यू आर दि मास्टर ऑफ योर ओन मेथोडोलॉजी। भवन्तः एव भवतां जानं कथं भवन्तः चालयिष्यन्ति तत् भवन्तः एव जानन्ति। अहं तु पैसेंजर रूपेण पार्श्वे उपविश्य यदि सर्वदा डायरेक्शन प्रदास्यामि एवं प्रकारेण जानं चालनीयम् एवं प्रकारेण न चालनीयम्, यदि कश्चन यात् क्राफ्ट मध्ये वा एरोप्लेन मध्ये स्थित्वा एव पायलट कृते उपदेशं ददाति, नहीं नहीं पायलट एवं प्रकारेण चालनीयं व्योमयानम् एवं प्रकारेण न चालनीयं, किं भविष्यति? दुर्घटना एव भविष्यति। अतः यू आर दि मास्टर ऑफ योर ओन मेथडोलॉजी। वयं तु दर्शकाः, वयं तु सहयात्रिणः एव भवामः। अतः प्रति सर्वे शिक्षकाः स्वस्व कौशलस्य उद्भावकाः भवन्तु, स्थानं कालं पात्रं च दृष्ट्वा, स्थानं दृष्ट्वा कालं दृष्ट्वा पात्रं दृष्ट्वा। स्थानांतरे कौशलस्य परिवर्तनं कर्तुं शक्यते, कालांतरे अपि कर्तुं शक्यते, पात्रांतरे अपि कर्तुं शक्यते। जे तु एवरेज छात्राः भवन्ति, जे उत्तमाः छात्राः भवन्ति, जे सर्वोत्कृष्टाः छात्राः भवन्ति, तेषां सर्वेषां छात्राणां कृते एका एव पद्धतिः समुचिता न भवति, कदाचित् कौशलस्य परिवर्तनम् आवश्यकं भवति। एतदर्थं परीक्षायाः प्राक् अस्माभिः ए बी सी डी एवरेज एक्सिलेंट एवं प्रकारेण गुड बेस्ट इति श्रेणीविभाजनम् अस्माभिः क्रियते। अच्छा भवतु, तदर्थं यथा एवरेज छात्राः कथं ज्ञानाहरणं करिष्यन्ति तदर्थमपि प्रशिक्षण पद्धति अस्माभिः एव उद्भावनीया। भवतु, अस्माकं सरस्वत्याः मातुः जगज्जन्याः जगज्जनन्याः सरस्वत्याः कृते यः महान् यज्ञः अस्माभिः आयोजितः तदर्थं संकल्पः कृतः, सः संकल्पः अस्माकं शुद्धसंकल्पः। तेन अद्य यत् व्याख्यानं क्रियते तद् व्याख्यानं भवति सप्तनवतितमं व्याख्यानं, अन्यत् व्याख्यानत्रयमेव अवशिष्टं विद्यते। पञ्चदश तारिकायाम् एकं व्याख्यानं, द्वाविंशति तारिकायां तु नवनवतितमं व्याख्यानम्, एकोनत्रिंशत् दिनाङ्के अस्माकं शततमं व्याख्यानं। महान् अयं मासः, यस्मिन् मासे सर्वेषां सिद्धान्तानाम् आलोचनं भविष्यति तथा तु यज्ञस्थले यज्ञकुण्डे पूर्णाहुतिः प्रदास्यते। सरस्वती अस्माकं सर्वेषां जननी एव माता एव भवति। सौभाग्यतः अद्य भवति मदर्स डे, मातृदिवसः अद्य समग्र विश्वे परिपाल्यते।
माता अस्माकं सर्वस्वमेव भवति जननं विहाय मातरं विहाय विश्वेस्मिन् किमपि न विद्यते। शंकराचार्य जगद्गुरु शंकराचार्यस्य जयंती उत्सव दिनद्वयात् प्रागेव अस्माभिः परिपालितः। प्रमोद चंद्र मिश्र महोदयेन एव संप्रति उक्तम् यत् पूर्व्यां गिरिनारी वन्ते आश्रमे अद्वैत ब्रह्माश्रमे जः सन्यासी आसीत् तस्य नाम भवति दिगंबर परमहंस अथवा तोतापुरी महाराज। सः कः आसीत् तस्य आदिः न केनापि ज्ञायते, तस्य जन्म कुत्र अभूत् न कोऽपि जानाति, किन्तु अस्माभिः तु एवम् अनुमीयते। शंकराचार्यः 2500 इयर्स एगो पुरी स्थानमेव आगतवान् अद्वैत ब्रह्मणः प्रचारार्थम् सर्वप्रथममेव भोगवर्धन मण्डपस्य तथा मुक्ति मण्डपस्य स्थापनां कृतवान्। सः दक्षिणतः आगतवान्, तोतापुरी महोदयः उत्तरतः आगतवान्। सः जगद्गुरु शंकराचार्यः जः कालाडी मध्ये जन्मग्रहणं कृतवान् सः दक्षिणदेशीयः आसीत्, किन्तु तस्य अप्रकटम्। सः ब्रह्मलीनः सञ्जातः केदारनाथ मध्ये, जस्मिन् केदारनाथ मध्ये तत्र मासद्वये एकवर्षात् प्रागेव अस्माकं महामान्याः प्रधानमन्त्रिणः समाधि मंदिर स्थापनमेव कृतवन्तः। अतः अयम् तोतापुरी महाराजः वा परमहंसः ततः एव केदारनाथ स्थानतः आगतवान्। आगत्य एव पूर्ज्यां समुद्रकूडे स्वर्गद्वारस्य धूलिधूसरित स्थाने सः अवदूतः। आसापास विदेर्मुक्तः धूलिधूसरित शरीरः एवं प्रकारेण तपस्वी मनस्वी महस्वी तेजस्वी आगत्य अन्ततो गत्वा सः गिरिनारी आश्रमं प्रति आगत्य तत्र एकम् आश्रमं संस्थाप्य स्वयमेव सः संस्थापकः तस्य आश्रमस्य। तर्हि सहजः सः केवलं जगद्गुरु शंकराचार्य, बहुवर्षाणाम् अनन्तरं सः आगत्य पुरीं प्रति आगत्य आगतवान्। एतदर्थम् आगतवान् यत् तेन 2500 इयर्स एगो अद्वैत ब्रह्म तत्त्वस्य प्रचारार्थं यत् अनुष्ठानं निर्मितं तत् अनुष्ठान पक्षतः उपयुक्त कार्यं क्रियते अथवा न क्रियते, मुक्तिमण्डपं स्वकीयं कर्तव्यं सम्पादयति न वा, भोगमण्डप अत्र भोगवर्धन मठपक्षतः पीठपक्षतः अद्वैतवादस्य प्रचारः भवति न वा, जगन्नाथ धर्म माध्यमेन विश्व भ्रातृत्व वार्तायाः प्रचारः भवति न वा इति पूर्वस्मिन् जन्मनि जे आसन जगद्गुरवः शंकराचार्यः ततः पूर्वं जे साक्षात् शंकरः शिवः शिवः आसीत्। अतः शिवावतार स्वरूपः तोतापुरी महोदयः शंकराचार्य स्वरूपः तोतापुरी महाराजः एव आगतवन्तः। अतः तत्र अद्वैत ब्रह्मणः एव ब्रह्म तत्त्वस्य एव प्रचारः प्रसारः सर्वत्र एव भवतु इति एवं प्रकारेण अद्य अस्माकं सरस्वत्याः सः एव उक्तवान्, कुपुत्रो जायेत क्वचिदपि कुमाता न भवति मदर्ष्टे। सः प्रमाणीकृतवान् यत् मातरं विहाय किमपि तत्त्वं न विद्यते। अतः जगद्गुरु आचार्य शंकरः सन्यासी धर्म आचरणानन्तरमपि गृहणानन्तरमपि यदा माता दिवंगता अभूत तस्मिन् समये सन्यास धर्मस्य उल्लंघनं कृत्वा धर्मशास्त्रस्य नियमम् उल्लंघ्य सः कालाडीं प्रति पुनः प्रत्यावर्तनं कृत्वा मातुः अन्त्येष्टिक्रियायां योगदानं कृतवान्, श्राद्धं च समर्पितवान्। धर्मशास्त्र नियमानुसारेण सन्यासी श्राद्धं न दद्यात्, किन्तु शंकराचार्यः धर्मशास्त्रस्य नियमस्य उल्लंघनं कृतवान्। किमर्थम्? मातुः कृते। कुपुत्रो जायेत क्वचिदपि कुमाता न भवति, जगदम्ब विचित्रमत्र किं परिपूर्णा करुणास्ति चेन्वयि, अपराध परम्परावृतं नहि माता समुपेक्षते सुखम्। इयं या पद्धतिः सा पद्धतिः मातृकल्पा पद्धतिः भवति, कुतः अस्माकं स्नेहेन माता तथा स्नेहेन शिशून् परिपालयति, तथा स्नेहपूर्णा काचन पद्धतिः मातृकल्पा पद्धतिः
अस्माभि उद्भावनीया आविष्करणीया जाम पद्धति आधारीकृत्य वयम छात्रामेव पाठयिष्यामः स्नेहेन सानन्दं तथा येन अस्माकम् अध्यापनं तेषां हृदयस्पर्शी भविष्यति अस्माकम् अनुसंधानस्य मार्गदर्शनं तेषां कृते हृदयस्पर्शी भविष्यति आनन्ददायकं भविष्यति भवतु हैप्पी मदर्स डे टू ऑल हैप्पी मदर्स डे उपलक्ष्य पुनरेकवारं सर्वेभ्यः अहम् अभिनन्दनं विनिवेदयामि मातुः कृपा एव केवलम् मातृ कृपा हि केवलम् मातृकृपां विहाय किमपि न भविष्यति शङ्करः अन्ततो गत्वा कथयति शिवः सवः शक्तिं विना शिवः शक्त्या युक्तः यदि भवति शक्तः प्रभवितुम् अतः अद्य ये अत्र योगदानं कुर्वन्ति मातृचरणाः अस्माकं कन्या अपि माता अस्माकं जाया अपि माता अस्माकं जननी अपि माता कान्ता अपि माता जत्र जत्र शक्ति विद्यते तत्र तत्र मातृत्वं विद्यते जत्र जत्र शक्ति जत्र जत्र प्रज्ञा विद्यते तत्र तत्र मातृत्वं विद्यते जत्र जत्र प्रतिभा विद्यते तत्र तत्र मातृत्वं विद्यते मातृत्वम् एकं विश्वजनिनं दर्शनम् एकं वैशुकं दर्शनम् एव भवति भवतु मातृचरणेभ्यः प्रणिपातं विनिवेद्य पुनः मातृसदृशी पद्धतिः एव अस्माकं संस्कृतशास्त्राणां परिप्रचारार्थं व्याख्यानार्थं समर्था एव भवतु इति उक्त्वा सर्वेभ्यः अत्र उपस्थितेभ्यः प्रवीणेभ्यः वर्ष्यांशेभ्यः सर्वेभ्यः एव सुहृद्भ्यः नमो वाकं विनिवेद्य ये तरुणाः अनुसन्धातारः अध्यापकाः छात्राः विद्यार्थिनः विद्यन्ते तेभ्यः सर्वेभ्यः शुभाकांक्षाः शुभाशीर्वादं विनिवेद्य मातुः प्रार्थनां करोति यत् मातुः कृपया जगदम्ब विचित्रमत्र किं परिपूर्णा करुणा अस्ति चेन्मयि हे मातः तव परिपूर्णा करुणा भवतु जया करुणया सर्वे जनाः सुखिनः भवन्तु निरामयाः भवन्तु न कोऽपि दुःखभाग् भवतु इति उक्त्वा पुनरेकवारं सर्वेभ्यः अभिनन्दनं विनिवेद्य विरमामि विस्तरात् धन्यवादाः नमस्काराः धन्यवादाः आचार्याः भवतां मार्गदर्शनं तु सर्वदा अस्माकम् अस्माभिः सह वर्तते शिक्षा विषये अनुसन्धानविषये भवताम् अनुभवः सर्वदा अस्माकं कृते पाठेयः भवति अद्य शिक्षा शास्त्रम् आधारीकृत्य आचार्याः देवदत्तमहोदयाः स्वभाषणं प्रदास्यन्ति अतः सन्दर्भेऽस्मिन् अहं तेभ्यः निवेदयामि यत् शिक्षा दर्शनम् आधारीकृत्य शिक्षाशास्त्रम् आधारीकृत्य स्ववचोभिः अस्मान् कृतार्थयन्तु इति हरि ओम् ध्वनि श्रूयते खलु मम सम्यक् हा श्रूयते श्रूयते अधुना कालस्तु 4:43 अस्ति तर्हि कियान् समयः अस्ति वदन्तु तथा करोमि 50 मिनिट्स् इति उक्तवन्तः तर्हि अहं प्रारभे अधुना महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा केंद्र पक्षतः आयोज्यमान शतज्ञान दीप व्याख्यानमाला अस्याम व्याख्यानमालायां सप्तनवतितमं व्याख्यान पुष्पं ग्रथितुम् अहमत्र आगतोऽस्मि अस्याम सभायां सभाध्यक्षः सन्ति आचार्यः हरे कृष्ण शतपथी महोदय अपि च आचार्य प्रबोधचन्द्र मिश्र महोदय अपि सन्ति अत्र अस्य कार्यक्रमस्य संयोजक डाक्टर् बुधेश्वर षडङ्गी महोदय कार्यक्रमस्य संचालक डाक्टर् सोमनाथ दास महोदय अन्ये विद्वांसः छात्रः
संस्कृत अनुरागिणश्च सर्वेभ्यो अभिवंद्य स्वीयं व्याख्यानं कर्तुं अग्रेसरामि। अहम स्क्रीन शेयर कुर्वन् अस्मि, पीपीटी विद्यते। यद् दृश्यते वा सम्यक्? हरि ओम्। यस यस दृश्यते। आम दृश्यते दृश्यते। अस्तु अद्यतनीय विषय विद्यते शिक्षण संप्रत्ययः उद्देशानि च। विषयमहं लक्ष्यीकृत्य अत्र विचाराः विषयाः के सन्ति तान् विषयान् पश्यामः। शिक्षा संप्रत्ययः कॉन्सेप्ट् ऑफ एजुकेशन इति एकः विषयः भवति। उपविषयत्वेन शिक्षण अधिगम संप्रत्यय कॉन्सेप्ट ऑफ टीचिंग एंड लर्निंग किन्नाम शिक्षण कोन खलु अधिगम अधिगम क्षेत्राणि लर्निंग डोमेन्स ततः परम लक्ष्यम अथवा एम अथवा उद्देश्यानि कानि भवितुम् अर्हन्ति। शिक्षण उद्देश्यानि कानि भवितुम् अर्हन्ति कानि अग्रे पश्यामः। सांख्यशास्त्रे वयं पश्यामः अथ त्रिविध दुःख आत्यन्तिक निवृत्तिर अत्यंत पुरुषार्थ प्रथमं सूत्रं। तर्हि अत्र सांख्योक्त दिशा दुःख निवृत्तिरेव प्रथम कल्पः अस्मदीयः। जगति तले यावन्तः मनुष्याः सन्ति विशिष्य प्राणिनः अपि सन्ति ते दुःखम् अनुभवन्ति। दुःखेभ्यो विमुक्ति तेषां प्रथम कल्प अथवा प्रथम लक्ष्यम् अस्ति। जगत्यस्मिन् नैका समस्या सन्ति भव्य समस्या सन्ति तासां परिणति यदि समये समस्यानां समाधानं न भवति तर्हि परिणति तु दुःखं जनयति। न कोऽपि जनः अस्ति यः दुःखं कामयति वाञ्छति वा। अतः दुःखं निराकर्तव्यं चेत् समस्या निराकरणीया। तर्हि तत्र का समस्या भव्या सन्ति सर्वासां समस्यानां मूला समस्या प्रधानभूता समस्या विद्यते अज्ञानम् अथवा अविद्या। यदि मूलसमस्यां परिहरामः अविद्यां परिहरामः अथवा अविद्यां निवारयामः तदानीम् अस्माकं दुःखं दूरी भविष्यति। तर्हि अज्ञानं निवारयितुं तत्र कः उपाय किं शरण्यं? तर्हि ज्ञानमेव शरण्यं तथा च उक्तमस्ति ज्ञानं मनुजस्य तृतीयं नेत्रं ऋते ज्ञानान्न मुक्ति ज्ञानमन्तरेण अथवा ज्ञानं विना मुक्तिर्नास्ति। अपि च भगवता श्रीकृष्णेनपि गीतायां सुस्पष्टं उदीरितं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिह अर्हसि। तर्हि मनुष्यः यदि बुद्धिमान् सन् अपि क्वचित् किं कार्यं किम् अकार्यं किं कर्तव्यं किं न कर्तव्यं तत्र को धर्मः को अधर्म इति सदसद विवेकं कर्तुं न प्रभवति। तदर्थं तत्र प्रमाणमस्ति शास्त्रम्। पूर्वोक्ते वचने किं जायते अस्माभिः यत् दुःखनिवृत्त्यर्थं प्रमाणभूतं शास्त्रज्ञानम् अनिवार्यम् इति फलितम्। शास्त्रज्ञानं सहसा भवितुं नार्हति तदर्थं काचित् व्यवस्था काचित् प्रणाली काचित् सरणी अपेक्षिता अस्ति।
तरी शास्त्रज्ञानाय शिक्षा व्यवस्था अपेक्षिता अस्ति, सा च शिक्षा व्यवस्था ब्रह्मचर्य आश्रमे कल्पिता अस्ति। प्राचीन वैदिक शिक्षा परंपरायां इमानि उपदेशानि तत्र पारस्कर गृह सूत्रे निर्दिष्टानि सन्ति। शिक्षायाः कानि उपदेशानि? तर्हि ओम अग्नये समेतं आहर्षं बृहते जातवेदसे यथा त्वमग्ने समिधा समिध्यसे एवमहं आयुषा मेधया वर्चसा पशुभिः ब्रह्मवर्चसेन समिन्धे। जीवपुत्रो मम आचार्यो मेधावी अहम् असानि निराकरिष्टो यशस्वी तेजस्वी ब्रह्मवर्चस्वी अन्नादो भूयासं स्वाहा। अत्र बहु किमपि कांक्षितमस्ति, आयुः अत्र कांक्षितमस्ति, मेधा कांक्षिता अस्ति, वर्चः अत्र कांक्षितमस्ति, पशवः कांक्षिता सन्ति, ब्रह्मवर्चसं कांक्षितमस्ति, एवम् अत्र बहु किमपि कांक्षितं, तर्हि तद् उद्देशत्वेन अत्र परिगणयितुं शक्यते। अधुना शिक्षा इति पदम् असकृत् अस्माभिः श्रूयते, साम्रेडं च उच्यते, कानु खलु शिक्षा इति जिज्ञासायां। संस्कृतभाषायां शिक्षा इति पदस्य व्युत्पत्ति अत्र दर्श्यते व्याकरणदृशा। शिक्षविद्योपादान इति धातुः अस्ति, अस्मात् धातोः अष्टाध्याय्यां सूत्रमस्ति गुरोश्च हलिति, तत्र भावे अप्रत्ययः भवति, तर्हि शिक्षा इति पदं निष्पद्यते। अस्य अर्थः भवति विद्याग्रहणम्, तर्हि विद्या उपादानम् इति तत्र अस्ति खलु, विद्यायाः उपादानं, तर्हि विद्यायाः ग्रहणम्। तर्हि शिक्षणं शिक्षा इति वक्तुं शक्यते। केचन शकर्ले शक्तौ इति धातुः अस्ति, कर्ले ततः अपि शक्तौ भवितुम् इच्छा शिक्षा इति पदस्य व्युत्पत्तिं दर्शयन्ति, परन्तु प्रकृत प्रसंगे शिक्षविद्योपादाने इति एतस्मात् धातु निष्पन्नं यत् पदमस्ति शिक्षा तदेव युज्यते। वेदाङ्गेषु अपि वर्णोच्चारणशिक्षा इति अस्ति, लाघवेन अत्र शिक्षा इति उच्यते। तर्हि षट्सु वेदाङ्गेषु अन्यतमं वेदाङ्गं विद्यते वर्णोच्चारणशिक्षा। शिक्षाया विद्यापदेनपि व्यवहारः भवति लोके। ज्ञानं मनुजस्य तृतीयं नेत्रमिति विद्या हि चक्षुरोपणं वर्णितः अस्ति। शिक्षया संसारस्य सुखं समृद्धि सुयश लौकिक पारलौकिक सुखं प्राप्यते। शिक्षा इति एकं व्यापकं पदम्। अस्यां शिक्षायां किं किम् अन्तर्हितं भवति, किं किं तत्र सन्निविष्टं भवति इति उच्यमाने, आधुनिकं यदि शिक्षा शास्त्रमस्ति पेडागोजि इति उच्यते, तत्र टीचिंग एंड लर्निंग शिक्षणम् अधिगमम् एतद्वयम् अत्र सन्निविष्टं भवति। शिक्षणाधिगमयोः शिक्षा संस्थिता। तर्हि शिक्षणस्य प्रधानं लक्ष्यं किमस्ति, किं लक्ष्यीकृत्य इदं शिक्षणं प्रवृत्तं भवति? तर्हि अस्य प्रधानं लक्ष्यं भवति छात्राणाम् अधिगमो विद्यते, छात्राणाम् अधिगमः जायेत इति लक्ष्यीकृत्य शिक्षणकार्यं प्रवर्तते। तर्हि उत्तमशिक्षणं कदा सम्भवति, तस्य किं मानमस्ति? तर्हि उत्तमशिक्षणं द्वयोः संस्थितं विद्यते। एकं तु भवति अध्यापकस्य विषयज्ञानं, अपरतः तस्य सम्प्रेषणकौशलम्। तर्हि एतदेव तत्र मालविकाग्निमित्रमिति नाटके कालिदासेन सम्यक् गणितमस्ति। श्लिष्टा क्रिया कस्यचित् आत्मसंस्था, संक्रान्तिरन्यस्य विशेषयुक्ता, यस्योभयं साधु सशिक्षकाणां धुरी प्रतिष्ठापयितव्यम्। श्लोकोऽयं प्रसिद्धः विद्यते इति कृत्वा अस्य व्याख्यानं न करोमि, सामान्यर्थः एवमेव विद्यते। कश्चन विषयज्ञानी भवति परन्तु शिक्षणे कुशलः न भवति,
कश्चन विषय संप्रेषणे कुशलः भवति परन्तु विषय ज्ञानं तस्य सविधे न भवति यस्य उभयं भवति विषय ज्ञानमपि सम्यक् अस्ति अपि च शिक्षणमपि चारु संपादयति तर्हि स एव उत्तम शिक्षकत्वेन परिगण्यते तर्हि शिक्षा कथं भूता भवति कथं प्रदीयते तदर्थं का सरणी का व्यवस्था अपेक्षिता अस्ति इति उच्यमानं तैत्तिरीय उपनिषदि तत्र पञ्च महासंहिता परिगणिता सन्ति तासु अन्यतमा संहिता विद्यते अधिविद्यं संहिता अधिविद्यं इति पदम् अव्यभावसमासः विद्यते अत्र तर्हि अत्र यः समासः जातः स विभक्त्यर्थे जातः अस्ति तस्मात् अत्र अर्थः भवति विद्या विषयकम् अर्थात् विद्या विषयकम् अस्ति इति तात्पर्यं संहिता एष विद्या विषयिणी अर्थात् विद्या कथं संप्राप्ता भवति तद् वर्णयति तर्हि आचार्यः पूर्वरूपम् अन्ते वा सुत्तररूपं विद्या सन्धि प्रवचनं सन्धानम् इति अधिविद्यम् विश्वस्मिन् विश्वे यत्रापि किञ्चन ज्ञानं प्रदीयते किञ्चन विद्याकर्म प्रवर्तते तर्हि नूनं तत्र घटकचतुष्टयम् अपेक्षितं भवति एकतः विषय विशेषज्ञ अथवा विषयज्ञानी गुरुः अथवा विद्यासु अन्ते वा विद्यार्थी भवेत् अनयो द्वयोः संयोगः विद्यानिमित्तं स्यात् अपि च अध्यापकनिष्ठं ज्ञानं छात्रेषु संक्रामयितुं सन्धानं कर्तुं तत्र साधनं भवति प्रवचनम् तर्हि इमे चत्वारः घटकाः प्रायः सर्वत्र भवन्ति अन्यथा विद्यादानं सुतरां दुष्करम् इति अहं मन्ये तर्हि घटकचतुष्टये प्रधानघटकः प्रधानपात्रम् आवहति आचार्यः आचार्यस्य यद् लक्षणं निरुक्ते विहितमस्ति आचार्यः कस्मात् कस्मात् कारणात् आचार्यः आचार्य इति उच्यते को नामत्र हेतु यस्मात् कारणात् आचार्यः आचार्यपदेन व्यपदिश्यते तर्हि तत्र लक्षणत्रयं कृतम् एकस्मिन् वाक्ये आचारं ग्राहयति आचिनोति अर्थान् आचिनोति बुद्धिमिति अभ्यासवशात् वयम् इदं वाक्यं ब्रूमः परन्तु तत्त्वमपि जानीमहे अग्रे तत् अहं स्पष्टीकरोमि द्वितीयम् आचार्यस्य प्रशंसा अत्र कृता अस्ति पारोवर्यवित्सो खलु वेदित्रेषु भूयो विद्यः कृशस्यो भवति आचार्यः कीदृशः स्यात् बहुश्रुत आचार्यः स्यात् यदि बहूनि श्रुतानि शास्त्राणि येन स बहुश्रुत् अर्थात् एकविद्यः आचार्यः न शोभते बहुविद्यः आचार्यः स्यात् अत एव नवशिक्षानीतौ साम्प्रतं तत्र बहूनां विद्यानां बहूनां शास्त्राणाम् अध्ययननिमित्तम् अध्यापननिमित्तं बलं दीयते विगतेषु शतवर्षेषु अथवा विगतशत अथवा ततः पूर्वं तदुत्तरवर्ति पञ्चाशत् वर्षेभ्यः प्रागपि त्रिंशत् वर्षेभ्यः प्रागपि प्रायः विद्वांसः बहूनां शास्त्राणां विद्वांसः भवन्ति स्म परन्तु गच्छता कालेन तत् पाण्डित्यं तद्वैदुष्यं क्षयम् अवापः तर्हि आचार्यः आचारं ग्राहयति इत्यस्य केन तात्पर्यम् आचार्यः स्वयं सदाचार्यस्सन् आचारं ग्राहयति तत्र आचार्यः न उपदिश्यते परं स्वीय आचरणेन स्वीयव्यवहारेण स्वीयप्रवर्तनेन शुद्धं शास्त्रपरिनिष्ठितम् आचारं ग्राहयति द्वितीयमत्र उक्तम् आचिनोति अर्थान् शब्दादीनं जगत्सर्वं शब्दादीनं सर्वं ज्ञानम्
अपि च शब्दः एव अर्थान् जगत्तले विद्यमानान् वस्तुजातान् सर्वान् वर्णयति। अतः एव अर्थान् इति सम्यक् जानीमहे। तदनुकूलं पदं प्रयुज्य शब्दार्थसम्बन्धं प्रकल्प्य यदि वयं छात्रान् बोधयामः तर्हि जगत्तले विद्यमाना नाना विद्याः अनायासेन छात्राः ग्रहीतुं पारयन्ति। तर्हि गुरुः तादृशः भवेत् यः नाना विद्या विभूषितः भवेत्। तृतीयमस्ति आचिनोति बुद्धिमिति। वैयक्तिकविभिन्नतां वयं पश्यामः। प्रतिछात्रं विलक्षणं विद्यते। प्रतिछात्रं बुद्धिः भिन्ना अस्ति। प्रतिछात्रं सामर्थ्यं भिद्यते। अतः तस्य भिन्न भिन्न सामर्थ्यं भिन्न भिन्न बौद्धिक योग्यतां परिलक्ष्य तदनुगुणं यदि अध्यापक मार्गदर्शनं करोति चेत् उचितम् इति मन्ये। छात्रस्य लक्षणं तदहं न करोमि। अधुना आचार्यस्य लक्षणम् अधुनैव मया सर्वं स्पष्टीकृतमस्ति। अन्ते वास्ति यथा श्रद्धावान् लभते ज्ञानं तत्प्रवसंयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिः अचिरणाधिगच्छति इति गीतायां सुस्पष्टम् उक्तम्। अधुना अस्माकं विषयः विद्यते शिक्षणम् इति। अत्र घटकचतुष्टये तृतीयघटकः अथवा तृतीयः भागः विद्यते प्रवचनम्। प्रवचने किम् अन्तर्भवति इति उच्यमाने शिक्षणपद्धतयः टीचिङ्ग् मेथड्स् शिक्षणव्यूह टीचिङ्ग् स्ट्रेटजीस् शिक्षणयुक्तयः टीचिङ्ग् टेक्निक्स् शिक्षणसूत्राणि टीचिङ्ग् मैक्सिम्स् शिक्षणकौशलानि टीचिङ्ग् स्किल्स् क्लास्रूम् डिसिप्लिन् इत्यादिकम् एतत् सर्वं पिण्डीकृत्य एकेन पदेन अत्र व्यपदिष्टमस्ति प्रवचनम्। कुशल अध्यापकः यः भवति तस्मिन् अध्यापके एते सर्वे गुणाः भवन्ति। तर्हि तत्र शिक्षणमपि अन्तर्भूतम् अस्ति। अध्यापनशैली कथं स्यादिति अथर्ववेदे बहु रम्यं वर्णितम् अस्ति। यत्किमपि अस्माभिः पठितं तद् मयि एव भवति इति प्रार्थनास्ति। एतत् वेदान्ते तद् वर्णितमस्ति। विद्याधिगमः कथं भवति श्रवणं मननं वेदिध्यासनं साक्षात्कारः। साम्प्रतिककाले श्रवणमपि तथा दृढतया न प्रवर्तमानमस्ति। मननं तु क्वचित् कविलोक्यते। वेदिध्यासं तु सुतरं नास्ति। साक्षात्कारस्तु खपुष्पायते। अधुना शिक्षणमिति प्रधानः विषयः अस्माकम्। तर्हि किन्नु खलु शिक्षणम् इति विचारः। शिक्षविद्योपादाने इति एतस्मात् धातो करणे ल्युटि प्रत्यये सति शिक्षणमिति पदं निष्पद्यते। अत्र करणे अस्ति प्रत्ययः। तर्हि शिक्षते बोध्यते अनेन इति शिक्षणम्। येन साधनेन येन उपकरणेन येन कर्मणा वा बोध्यते शिक्षते तन्नाम शिक्षणम्। अस्य एकं लक्षणं मया अकारि अस्ति अकारि। शिक्षणं नाम अधीतस्य अधिगतस्य वा ज्ञानस्य परत्र छात्रेषु सङ्क्रामयितुम् उपयुज्यमानम् अधिगमेकनिष्ठं निर्दुष्टं साधनं शिक्षणम्। अत्र अध्यापकः विषयज्ञाननिष्ठः भवति। विषयविशेषश्च ज्ञानी भवति। स यत्किञ्चित् ज्ञानं भवति अमूर्तं भवति अदृश्यं भवति अनिर्वचनीयं भवति तद् ज्ञानं छात्रेभ्यः प्रदातुम् उत्सुकः भवति। तर्हि स किं कुर्यात्? तर्हि यदा स शिक्षणकर्म करोति तदानीं तस्य शिक्षणं कथं भवति इति उच्यमाने तस्य यद् ज्ञानं भवति तस्य मस्तिष्के बुद्धौ वा परत्र छात्रेषु स सङ्क्रामयितुम् उत्सुकः अस्ति। तदर्थं तस्य लक्ष्यमस्ति छात्राणाम् अधिगमनम्। तदर्थम् उपयुज्यमानं यत् साधनं भवति वाचिकं वा अन्यत् किमपि उपकरणादिकम् आदाय वा तत् साधनमपि निर्दुष्टं भवेत्। अर्थात् तस्य वाग्झरि तस्य वाग्विन्यासः निर्दुष्टबोधगम्यः भवेत्। तदानीमेव तत् शिक्षणं भवितुम् अर्हति। तर्हि अस्य मानं किमस्ति? एतत् शिक्षणं प्रामाणिकं। तर्हि यदा शिक्षणं भवति
फलरूपेण फलत्वेन अधिगमो यदि जायते तदानीं तत् शिक्षणं सफलमिति मन्तव्यम्। तर्हि अधिगमो नाम कः इति जिज्ञासा भवति। अधिगमो नाम शिक्षणेन अनुभवेन प्रशिक्षणेन प्रसङ्गेन परिस्थित्या वा जीवस्य व्यवहारे जायमानं सापेक्षिकं शाश्वतं परिवर्तनम्। तर्हि बहवः छात्राः कक्षायां पठन्ति शृण्वन्ति परन्तु तत्त्वतः परमार्थतः तेषाम् अधिगमो सम्पद्यतेन वा इति महान् सन्देहः। तर्हि अत्र तस्य लक्षणं क्रियते यदि अधिगमो नाम शिक्षणेन यदि टीचिङ्ग् भवति स्वीय अनुभवेनापि सु विद्यार्थी अथवा प्रशिक्षणं भवति तर्हि ट्रेनिङ्ग् भवति अथवा काचित् घटना काचित् कश्चन प्रसङ्गः अथवा काचित् परिस्थितिः भवति चेत् अथवा कापि विशिष्टा स्थितिः तया स्थित्या अथवा तया परिस्थित्या अथवा प्रसङ्गेन जीवस्य व्यवहारे परिवर्तनम् आयाति तदपि परिवर्तनं शाश्वतम् अपेक्षितमस्ति। यथा गौतमबुद्धेन किं दृष्टं तत्र वृद्धः ततः परं कश्चन रोगी ततः परं कश्चन मृतः ततः परं सन्यासी। तर्हि दर्शनेन किं जातं काचित् विशिष्टः परिस्थितिः आसीत् विशिष्टं दर्शनम् आसीत् विशिष्टः प्रसङ्गः आसीत् तस्य मनसि महत् परिवर्तनम् आगतम् तस्य जीवनमेव परिवर्तितम्। तर्हि एवं भूतं यद्भवति परिवर्तनं तदेव अधिगमिति उच्यते। साम्प्रतिके युगे शिक्षा इति यत्पदं प्रचलितं वर्तते तत्तु आङ्ग्लभाषायां तर्हि इस् इक्वल् टु एजुकेशन् इति वयं वदामः। तर्हि आङ्ग्लभाषायाम् एजुकेशन् यदस्ति तस्य व्युत्पत्ति तस्य डेरिवेशन् तस्य निर्वचनं कथं भवितुम् अर्हति तत् पश्यामः। लेटिन् भाषया इत्यस्य अन्तः अर्थः भवति इत्यस्य तात्पर्यं भवति अन्तः इन्टर्नल् भवति डेको इति पदस्य बहिरानयं टु ब्रिङ्ग् औट् आभ्याम् ई डिको पदाभ्यां निष्पन्नं वर्तते एडुकेशन् अथवा एजुकेशन्। एवं प्रकारेण एजुकेशन् टु लीड् फोर्थ् इति पदस्य अर्थः भवति अभ्यन्तरात् बहिरानयनम् इति तात्पर्यम्। तर्हि अभ्यन्तरात् बहिरानयनम् इत्यस्य किं तात्पर्यं बालके छात्रे वा ये गुणाः भवन्ति यत् सामर्थ्यं भवति या प्रतिभा भवति या विशिष्टा बुद्धिः भवति यत् कौशलं भवति अथवा तत्र अन्तर्निहितं यद् सामर्थ्यं या शक्तिः या सुप्ता शक्तिः भवति तत्सर्वं बहिरानयनम् आभ्यन्तरात् बहिरानयनम् इति एतस्य लेटिन् भाषाया व्युत्पत्तित्रयं प्रचलितम्। अधुना अत्र पदत्रयमस्ति अत्र एडुकेटम् एडुकेयर् एडुसीर् इति। तर्हि एकैकस्य पदस्य ईषदर्थः भिद्यते। तर्हि एडुकेटम् टु टीच् एक्ट् आफ् टीचिङ्ग् आर् ट्रेनिङ्ग् इति अर्थाः सन्ति प्रशिक्षणं शिक्षणकार्यं शिक्षणं वा इति। एडुकेयर् यदस्ति तत्र टु एडुकेट् टु ब्रिङ्ग् अप् टु रेस् अग्रेसरणं बहिरानयनं विकासकरणं चेति। एडुसियर् इत्यस्य अर्थः भवति टु ब्रिङ्ग् फोर्त् टु हेड् फोर्त् टु लीड् औट् विकासोत्पादनम् अथवा तस्य प्रोत्साहनम् अग्रेसारणम् इति भवितुम् अर्हति। एतस्यैव उपब्रह्मणम् अस्ति शिक्षा शिक्षविद्योपादान्य धातु भारतीय शास्त्रेषु यद् शिक्षा इति पदस्य व्युत्पत्ति अथवा निर्वचनं दत्तम्। आङ्ग्लभाषायाम् एडुकेशन् इति पदम् अस्ति तस्य मात्र अर्थः दत्तः अस्ति। अधुना पदमस्ति उद्देश्यम् इति आब्जेक्टिव् प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। तर्हि यत्किञ्चित् कर्म कुर्मः तस्य किञ्चन उद्देश्यं भवति किञ्चन लक्ष्यं भवति कानिचन उद्देशानि भवन्ति। तर्हि यदा उद्देशं स्पष्टं न भवति तर्हि अस्माकम् अभीष्टमपि न प्राप्यते। प्रायः विद्यालयेषु अध्यापनं यादृच्छिकरीत्या कामकारतः विधीयते तस्मात् संस्कृतस्य यादृक् अध्यापनं यादृक् फलम् अपेक्षितम् अस्ति तत् फलं न दृश्यते। गतानुगतिको लोक इति मत्वा यथा कथञ्चित्
काले अपन कुर्वन्तः सन्ति फलं तु नास्ति तथा अपेक्षितरीत्या। तर्हि अधुना उद्देश्यम् अस्माभिः ज्ञातव्यं शिक्षणस्य प्रमुखं लक्ष्यं छात्रस्य अधिगमम्। अधुना अत्र सावधानेन अस्माभिः ज्ञातव्यं लक्ष्यं भिन्नमस्ति उद्देश्यं भिन्नमस्ति। तत् कथमस्ति किञ्चित् अग्रे तस्य उपगृह्णनं करोमि अहम्। शिक्षणस्य प्रमुखं लक्ष्यं छात्रस्य अधिगमम्। लक्ष्यम् एकं भवति प्रधानं भवति। अधुना अध्यापक यदि शिक्षणकर्म करोति तर्हि तस्य प्रधानं लक्ष्यं टार्गेट् भवति अधिगमम्, अर्थात् सम्पूर्णपाठस्य परिपूर्णबोधम् अथवा व्यवहारपरिवर्तनं वा अथवा तस्मिन् किञ्चन कौशलं वा तद्विषयकव्यवहारपरिवर्तनं वा आगच्छति। तदेतद् व्यवहारपरिवर्तनं निश्चित उद्देशक्रियामन्त्रेण न सम्भवति। एतद् व्यवहारपरिवर्तनं केवलं श्रवणमात्रेण अथवा किञ्चन भाषणमात्रेण न सम्भवति। तदर्थं निश्चित उद्देशक्रियामन्त्रेण तत्र उद्देशानि निश्चितानि स्युः, अपि च क्रिया अपि तदनुकूला स्यात्, ततः परमेव एतत् सम्भवति अन्यथा। तस्मात् उद्देश्यं किमस्ति इति जिज्ञासा। उद्देश्यं नाम अस्माकम् अभीष्टम्, अध्यापकस्य अभीष्टं किम्, किं लक्ष्यीकृत्य, किम् उद्देश्य, किं तस्य अभीष्टम् अस्ति, किं मनसि कृत्य सः प्रवर्तते, तस्य मूलधारणा का अस्ति, तस्य इच्छा का विद्यते, ज्ञानिच्छां मनसि कृत्य सः प्रवर्तते। तर्हि अत्र उच्यते उद्देश्यं नाम अस्माकम् अभीष्टं, मूलधारणा, प्रवृत्तयः, इच्छा, प्रेरकतत्वानि, किं तत् तत्त्वम् अस्ति यत् प्रेरयति अस्मान् तत् कर्म कर्तुम्। उद्देशं नाम अधिगमात् परम् अध्येतरि जायमानस्य सङ्कल्पितपरिवर्तनस्य कथनं। यदा अध्यापकः पाठपाठनात् प्राक् पाठसन्नाहं करोति तर्हि कानिचन उद्देशानि स लिखति अथवा मनसि निदधाति। तर्हि तानि उद्देशानि किं कुर्वन्ति? अध्येतरि अध्यापनात् परं जायमानं यत् परिवर्तनं भवति तस्य परिवर्तनस्य वाक्यरूपेण कथनम् अथवा सङ्कल्पपत्रमस्ति, एतत् मया साधनीयम् इति। उद्देशस्य लक्षणमस्ति दिशानिर्देशकरणम्। उद्देश्यम् उद्देशं नाम दिशानिर्देशकरणम्। अत्र पदं निष्पद्यते कुत उपसर्गपूर्वकं, दिशधातु कर्मणि अण्यत् प्रत्यय भवति, उद्देश्यते यत्तत् उद्देश्यम्, यस्य अर्थः भवति दिशानिर्देशकरणं। तर्हि तत्र छात्रेभ्य दिशानिर्देशकरणं क्रियते अथवा किं कथम् अधिगन्तव्यं, किम् अधिगन्तव्यं, व्यवहारे कथं परिवर्तनम् आनेतव्यम्, अस्य तात्पर्यं किं, तत्सर्वं तत्र स्फूर्यते, लक्ष्यं प्रति प्रेरयति च। अधुना लक्ष्यम् उद्देश्यम् अनयोः द्वयोः मध्ये भेदः विद्यते, तदेव अहं स्पष्टीकरोमि। आदौ लक्ष्यम् अपि च उद्देश्यं किमस्ति तत् किञ्चित् जानीमहि। उद्देश्यम् अधिकृत्य NCERT राष्ट्रीय शैक्षिक अनुसन्धान प्रशिक्षणपरिषदा प्रस्तुता परिभाषा, NCERT इति प्रसिद्धा संस्था विद्यते भारतस्य। उद्देश्यं नाम स बिन्दुरस्ति, अभीष्टं वा अस्ति, यस्यां दिशि कार्यं क्रियते। यस्यां दिशि कार्यं क्रियते इति तात्पर्यं किमस्ति? यस्यां दिशि शिक्षणकार्यं क्रियते, अथवा शिक्षणं यदा क्रियते तस्य शिक्षणस्य काचित् दिशा भवति, तां दिशं लक्ष्यीकृत्य तत् कार्यं क्रियते। अथवा उद्देश्यं नाम तद् व्यवस्थितपरिवर्तनं यत् क्रियया प्राप्यते, अथवा अध्यापकस्य शिक्षणक्रियया, शिक्षणकर्मणा वा व्यवस्थितपरिवर्तनं यदि प्राप्यते छात्रेषु, जायते वा, तर्हि तद् उद्देश्यमिति वक्तुं शक्यते। उद्देश्यता क्रिया छात्रेषु अपेक्षितपरिवर्तनम् आनयति। यदि अध्यापकः सङ्कल्पयति, अध्यापकः उद्देश्यं मनसि कृत्य प्रवर्तते, तर्हि निश्चयप्रत्यं छात्रेषु परिवर्तनम् आनयति। तत्र एतद् दातव्यं यद् लक्ष्यम् उद्देश्यम् अनयोः भेदः विद्यते। एकम् उदाहरणं ददामि, लक्ष्यम् उद्देश्यम् अनयोः कः भेदः। यथा कश्चन तितीर्षु अस्ति अथवा नदी
ततः अपरतीरं गन्तुम् इच्छति नदी अस्ति मध्ये तर्हि कथं गन्तव्यं गम्यं कथं प्राप्तव्यं तर्हि सः किं करोति यत्र जलं न्यूनं भवति तत्र पाषाणखण्डानि न ददाति पाषाणखण्डेषु पदानि अथवा स्वीय पादौ निधाय अग्रे अग्रे सरति पदक्रमणं करोति ततः परं नदी अपरतीरं प्राप्नोति नदी अपरतीरं तस्य लक्ष्यमस्ति तत्र निहितानि पाषाणखण्डानि उद्देशानि सन्ति तर्हि एकैकं पाषाणखण्डम् अतिक्रम्य तस्य स गम्यं लक्ष्यं प्राप्नोति तद्वत् अध्यापकः यदा शिक्षणकर्म करोति तर्हि लक्ष्यं सहसा न प्राप्नोति तदर्थं बहूनि आवान्तरकर्माणि करणीयानि भवन्ति बहूनि लघु लघु उद्देशानि प्राप्तव्यानि भवन्ति यदा इमानि उद्देशानि प्राप्तानि भवन्ति तदानीं परिपूर्णं लक्ष्यं प्राप्यते इति तात्पर्यं तर्हि उद्देशानि स्पष्टानि भवन्ति निश्चितानि भवन्ति मापनयोग्यानि भवन्ति यदि कश्चित् एतद् उद्देशम् अस्माभिः निश्चितं तर्हि अध्यापकः पाठ्यते उद्देशं लक्ष्य निश्चित्य तर्हि तद् वयं मातुं शक्नुमः तद् उद्देशम् अस्माभिः साधितं न भवति अत एव पाठ्ययोजनायाम् उद्देशलेखनावसरे उद्देशानि तथा लेखनीयानि यत् स्पष्टं भवेत् मापनयोग्यं स्यात् द्रष्टुं शक्यं स्यात् इति तात्पर्यम् इमानि उद्देशानि लक्ष्यं पूरयन्ति अधुना यदि उद्देशं भवति तस्य स्वरूपं कथं भवति तत् किञ्चित् अस्माभिः ज्ञातं परन्तु तत्र घटकत्रयमपि भवति यथा एकः घटकः विद्यते अभीष्ट अभिमुखदिशा तत्र यः अध्यापकः भवति तस्य काचित् दिशा भवति गम्यं प्रति तर्हि अभीष्टदिशा भवति तां दिशां लक्ष्यीकृत्य एव स प्रवर्तते अपेक्षितपरिवर्तनं फलं वा छात्रेषु यदपेक्षितपरिवर्तनं सः कामयति तदपि तत्र उद्देशे भवति तद् अपेक्षित परिवर्तनं कथं प्राप्यते तदर्थं काचित् क्रिया अपेक्षिता भवति किञ्चन कर्म अपेक्षितं भवति एतत् सर्वं पिण्डी भूत्वा अथवा पिण्डीकृत्य एकेन पदेन तद् निर्दिश्यते इदं नाम उद्देश्यन्ति ततः परं किन्नाम निर्देशनम् अभीष्टप्राप्त्यर्थं सूचना अभीष्टप्राप्त्यर्थं दिशा अभीष्टप्राप्त्यर्थं सङ्केतप्रदानम् इति निर्देशनम् इति वक्तुं शक्नुमः एवं रीत्या अस्माभिः ज्ञातं का न खलु शिक्षा शिक्षायाः अथवा विद्यायाः प्राप्तेः उपायः अथवा सरणि ततः परं तत्र विद्यमानघटकचतुष्टयं ततः परम् अस्माभिः दृष्टम् उद्देशं नाम किम् अथवा उद्देशानि कानि भवन्ति लक्ष्यं नाम किम् अधुना विस्तरण उद्देशानि पश्यामः शिक्षणस्य फलम् अथवा शिक्षणस्य लक्ष्यमस्ति अधिगमः अधिगमः इति उच्यमाने छात्रेषु जायमानं सापेक्षिकं शाश्वतं परिवर्तनम् तर्हि एतत् परिवर्तनं तत्र त्रिधा भवति अथवा अस्य अधिगमस्य क्षेत्राणि स्कोप् त्रिधा विभक्तमस्ति संजानात्मक अधिगमक्षेत्रम् एतदुच्यते कॉग्निटिव डोमेन इति द्वितीयमस्ति मनोगत्यात्मक पक्ष अथवा क्षेत्रम् एतदस्ति साइकोमोटर डोमेन तृतीयं भवति भावात्मक पक्ष अथवा क्षेत्रम् एतद् भवति एफेक्टिव डोमेन अध्यापकः यदा पाठयति छात्रेषु यः अधिगमः सम्पद्यते सोऽयम् अधिगमः एवं त्रिषु पक्षेषु भवितुम् अर्हति सञ्जानात्मकपक्षेपि अधिगमः भवितुम् अर्हति मनोगत्यात्मकपक्षेपि अधिगमः भवितुम् अर्हति भावात्मकपक्षेपि अधिगमः भवितुम् अर्हति त्रिषु पक्षेषु समुचित अधिगमः सम्पद्येत् इति अति आवश्यकमस्ति अधुना प्रथमः यः पक्षः विद्यते सञ्जानात्मक अथवा ज्ञानात्मकपक्षः
तर्हि तद् ज्ञानात्मकपक्षे कानि उद्देशानि भवितुम् अर्हति, अर्थात् ज्ञानात्मकपक्षं दृढीकर्तुम् अथवा छात्रेषु ज्ञानात्मकपक्षं वर्धयितुम् अथवा छात्रेषु ज्ञानात्मक अधिगमं वर्धयितुम् ज्ञानात्मक अधिगमपक्षं वर्धयितुम् अध्यापकः कानिचन उद्देशानि तत्र सङ्कल्पयति, लिखति। तर्हि तद्विषये जानीमहे, आदौ ज्ञानात्मकपक्षे के के विषयाः भवन्ति, स्कोप् क्षेत्रं किं किं भवति। तत्र विशिष्टतथ्यानां ज्ञानं, विशिष्टतथ्यानाम् अधिगम उपायानां ज्ञानं, मान्यतानां कान्सेप्ट् भवन्ति, परम्पराणां च ज्ञानं, प्रक्रियाणां घटनानां गतिविधेः ज्ञानं, विधीनां प्रविधीनां ज्ञानं, यत्किञ्चित् विषयान्तर्गतानां वर्गीकरणानां श्रेणीनां ज्ञानं, क्लासिफिकेशन् कुर्मः, गुणधर्मान् आधारीकृत्य सिद्धान्तानां प्रिन्सिपल्स् अथवा तस्य जनरलैजेशन् सामान्यकरणस्य ज्ञानम्, एतत् सर्वं तत्र कतिपयमुख्याः बिन्दवः सन्ति। केवलं तत्र स्थालीफलकेन कतिपयबिन्दवः अत्र निर्दिष्टाः सन्ति। ज्ञानात्मकपक्षे अथवा तस्य क्षेत्रम् एतेषु बिन्दुषु भवति इति वक्तुं शक्यते। तर्हि सञ्जानात्मक उद्देशानि कानि कानि भवन्ति, तस्य वर्गीकरणम् अत्र कृतमस्ति। सञ्जानं नाम केवलं ज्ञानं नास्ति, तस्य षोडः विभागः विद्यते। कोऽपि किञ्चन अधिगच्छति तर्हि अधिगमस्य स्तरः, अधिगमस्य लेवल्, हेरार्कि कथं भवति? केवलं ज्ञानं भवति वयं कुर्मः, परन्तु तत्र महान् अर्थनिहितः विद्यते। स महान् अर्थः कः? तर्हि विभागः कीदृशः भवति? तर्हि बेन्जामिन् ब्लूम्, सैमुअल बेन्जामिन् ब्लूम् महोदय अस्य षोडा विभागः करोति। षट् प्रकारकान् सूचयति, ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनम्। एतस्य स्पष्टीकरणम् अहम् अग्रे करोमि। आदौ एतत् जानीमः, ब्लूम्स् अधिगम वर्गीकरणम्, एतत् अतीव प्रसिद्धमस्ति शिक्षाशास्त्रे, ब्लूम्स् टेक्सोनमी इति उच्यते। रिमेम्बरिङ्ग्, अण्डर्स्टाण्डिङ्ग्, अप्लायिङ्ग्, एनलैजिङ्ग्, एवेल्युएटिङ्ग् एण्ड् क्रियेटिङ्ग्। तर्हि यद्यपि अत्र दर्शितमस्ति पिरामिड् मध्ये, एतत् संशोधितमस्ति, पूर्वम् अत्र किञ्चित् भिन्नम् आसीत्। ब्लूम् महोदयस्य यद्विद्यते तद् नालेज्, अण्डर्स्टाण्ड्, अप्लै, एनलैज्, अत्र एवेल्युएटिङ्ग् क्रियेटिङ्ग् स्थाने किमस्ति, सिन्थेसिस्, अत्र एनालिसिस्, सिन्थेसिस् एण्ड् इवेल्युवेशन् एवमासीत्। तस्य परिवर्तनं जातम्, अहं तद् दर्शयामि अग्रे। यदा अध्यापकः अध्यापयति तर्हि स किम् उद्देश्य अध्यापयति? किञ्चन लक्ष्यं भवति, किन्तु तत्र उद्देशानि बहूनि भवन्ति। तर्हि अत्र फेसेट् त्रयम् अथवा डोमेन् त्रयम् अस्ति, बालकस्य बौद्धिकविकासः, बालकस्य भावात्मकविकासः, बालकस्य क्रियाकौशलात्मकविकासः। तर्हि बालकस्य बौद्धिकविकासः इति उच्यमाने सञ्जानात्मकविकासः, कोग्निटिव् डोमेन्। तर्हि बौद्धिकविकासः कथं भवति? तत्सर्वं तत्र कति तत्र हेरार्कि अथवा कति सोपानानि अथवा कति तत्र स्तराः सन्ति, तर्हि षड् स्तराः सन्ति इति दर्शितं मया। भावात्मक तत्र पक्ष यदा वृद्धिं गच्छति तत्रापि षट् पञ्चस्तराः भवन्ति। मनोगत्यात्मकपक्षस्य यदा विकासः भवति तदा तत्रापि पञ्चस्तराः भवन्ति, तदग्रे दर्शयामि। तर्हि एतत् त्रि हेच्, हेड्, हर्ट् एण्ड् हेण्ड्स्, एतत् केवलम् उपलक्षणम् अस्ति। हेड् इति उच्यमाने बालकस्य बौद्धिकविकासः अथवा सञ्जानात्मकविकासः, सञ्जानपक्षस्य प्रगति, अभिवृद्धि, वर्धनम्। भावात्मकपक्ष इति उच्यमाने हर्ट्, यत्किञ्चित् स पठति अथवा शृणोति, अधिगच्छति, तर्हि तदनुकूलं तस्य मनसि भावा जायन्ते। यदि भावं विना तत्र रसादिक अनुभूतिः न भवति, यथा
नवरसा सन्ति, नवरसेषु स्थायी भावः भवति। यदि भाव भाव नास्ति तत्र कुत्रापि तर्हि रसानुभूति सर्वथा सुतरां न भवति। तर्हि सुख दुःख अनुभूति मनुष्यत् भवति, तद् सर्वथा यदि भाव नास्ति चेत् जडीभूत भवति, संवेदनहीन भवति। अतः मनुष्येषु उत्तम भावानाम् आपादननिमित्तं भावात्मक विकासः नितान्तः अपेक्षितः अस्ति। साम्प्रतिके काले संजानात्मक विकासः, संजानात्मक पक्षस्य उपरि बलं तु महत् दीयते, यथा इंजीनियरिंग, डॉक्टर अथवा चार्टर्ड अकाउंटेंट, आईएएस ऑफिसर। परंतु भावात्मक विकास निमित्तं यथा स दयालु भवेत्, करुणापरः भवेत्, सहयोगी भवेत्, परोपकारी भवेत्, सज्जना भवेत्, अपि च अन्येषां दुःखेषु तस्य दुःखनिवृत्तिनिमित्तं तस्य योगदानं भवेत्, स आत्मानं दृष्ट्वा अन्यानपि द्रष्टुं, यथा आत्मानं पश्यति तथा अन्यानपि द्रष्टुं तस्य सामर्थ्यं भवेत्। केवलं स्वार्थपरो न स्यात्, परमार्थपरो भवेत्। तदर्थं भावात्मकपक्षस्य विकासः नितान्तः अपेक्षितः अस्ति। तदर्थम् अत्र हर्ट् इति दत्तम्। तृतीयमस्ति, केवलं ज्ञानं भवति चेत् मानवस्य विकासः न सम्पद्यते, जीवननिर्वहनिमित्तं कौशलम् अपेक्षितमस्ति, कला अपेक्षिता अस्ति, शिल्पम् अपेक्षितमस्ति। तर्हि अत्र साइकोमोटर डोमेन एतदेव सूचयति। वस्तुतः अस्य तात्पर्यमस्ति कर्म करणे अस्माकं कौशलं, तत्कर्म किमपि भवतु, वाचिकं भवतु, शारीरिकं भवतु, अन्यत् कथमपि भवतु, परन्तु कर्मणि यदि कौशलं भवति तर्हि जीविकोपार्जनं सुखेन कर्तुं शक्नुमः। ज्ञानं केवलं भवति, कर्मरहितं भवति, तर्हि फलं नास्ति। कर्म अस्ति, कौशलमस्ति, परन्तु ज्ञानं विना अस्ति तर्हि तत् कौशलमपि वैयर्थ्यम् आपद्यते। तस्मात् ज्ञानयुतं यदि कौशलं भवति तर्हि तद् सुखं प्रयच्छति। यथा अधुना सङ्गणकयन्त्रम् अस्ति, तत्र वैज्ञानिकैः किं कृतं, तत्र ज्ञानमपि अस्ति, ज्ञानानुगुणं तत्र कौशलमपि तैः प्रयुक्तम्। अतः महत्कार्यम् अनायासेन सङ्गणकयन्त्रं साधयति। सङ्गणकयन्त्रं तु निर्मितम् अस्माभिः, परं मनसि यदि दयाभावकरुणा नास्ति तर्हि कोऽपि म्रियते वा, कोऽपि कष्टम् अनुभवति वा, तर्हि तद्विषये अस्माकम् उपेक्षा भवति चेत् तद् न मानवरूपेण, मानवमूल्यरूपेण तु तद् उचितं नास्ति। यथा साम्प्रतिककाले वयं पश्यामः, कोरोना काले अपि वयं दृष्टवन्तः। अतः पक्षत्रयविकासनिमित्तं तत्र अध्यापनात् प्राक् उद्देशानि कानिचन त्रिषु पक्षेषु निश्चीयन्ते। तर्हि बेन्जामिन् ब्लूम् महोदय कथं तद् वर्गीकरणम् अकार्षीत् तद् वयं पश्यामः। ब्लूम्स् टेक्सोनमी अथवा ब्लूम्स् अधिगमवर्गीकरणं यदुच्यते तस्य आविष्कर्ता बेन्जामिन् सैमुएल ब्लूम् अस्ति, अत एव अस्य नाम्ना एतत् प्रसिद्धमस्ति। ब्लूम् अधिगमवर्गीकरणं नाम युक्तीनां विचाराणां संयोजनम् अथवा वस्तूनां समूहीकरणस्य पद्धति। यद्यद् ज्ञानं स अर्जयति तस्य समूहीकरणं कथं करोति, तस्य क्रमिकतया तस्य कथम् उपस्थापयति, तदेव तत्र टेक्सोनामि अथवा अधिगमवर्गीकरणम् इति उच्यते। अत्र पश्यन्तु, यदि अध्यापकः छात्रान् पाठयति तर्हि आदौ छात्रः शृणोति, पश्यति, तर्हि किञ्चन ज्ञानं स अर्जयति, इदं किञ्चित् इति। यथा अयोध्यायाः राजा दशरथः इति सामान्यज्ञानम् अस्ति। ततः परम् अवबोधस्तरे गच्छति अयोध्यायाः राजा दशरथः, तस्य चत्वारः पुत्राः रामः, लक्ष्मणः, भरतशत्रुघ्नः। स रामं प्रणाति स्म अधिकं,
रामं युवराजं कर्तुम् इच्छति स्म एतत् सर्वम् अवबोधि आगच्छति तर्हि आदौ किञ्चित् सामान्यमेव ज्ञानं भवति तद् ज्ञानस्तरे आयाति तद् विषयकं तद् व्यक्तिसम्बद्धं ज्ञानं यथा यथा अग्रे अग्रे गत्वा विस्तृतं भवति तद् अवबोधस्तरे गच्छति सम्यक् ज्ञानाति तद् विषयकं गुणधर्मान् जानाति ततः परम् अर्जितस्य ज्ञानस्य अवबोधस्य अनुप्रयोगं यदा करोति व्यवहारे तदानीं तद् अप्लिकेशन् अथवा अनुप्रयोग इति वयं कुर्मः तर्हि यदा स शृणोति पश्यति जिघ्रति तर्हि तस्य प्राथमिकं यत् ज्ञानं भवति अथवा प्राथमिक अधिगम इति वयं कुर्मः तर्हि निम्नस्तर अधिगमस्ति द्वितीयस्तरे अवबोधः भवति किञ्चित् सम्यक् जानाति यदा सम्यक् जानाति तस्य अनुप्रयोगं कर्तुं सत्र भवति तस्य व्यवहारे तर्हि एतद् स्तरत्रयं निम्नस्तरचिन्तनम् इति वदति ब्लूम् महोदय ततः परम् अग्रे एतत् स्तरत्रयम् आदाय एव स विश्लेषणं कर्तुं प्रभवति संश्लेषणं योजयितुं प्रभवति ततः परं मूल्याङ्कनमपि कर्तुं प्रभवति एतत् चिन्तनं कीदृक् विद्यते इति उच्यमाने उच्चस्तरचिन्तनं हायर् लेवल् थिङ्किङ्ग् यावत्पर्यन्तम् एतद् षट्कं यदस्ति अर्थात् ज्ञानम् अवबोध अनुप्रयोगविश्लेषणं संश्लेषणं मूल्याङ्कनं प्रथमं विना द्वितीयं भवितुं नार्हति द्वितीयं विना तृतीयं भवितुं नार्हति यथा ज्ञानं तद्विषयक किमपि न जानाति चेत् अवबोधः सर्वथा दुष्करः ज्ञानं जातम् अधुना तदाधारेण तद्विषये विस्तरणस्य ज्ञातुं प्रभवति यद् विस्तरेण ज्ञातं तस्य अनुप्रयोगः तदानीमेव कर्तुं प्रभवति यदा सम्यक् स ज्ञातवान् उदाहरणरूपेण सङ्गणकयन्त्रम् अस्ति तस्य नाम श्रुतं परन्तु सङ्गणक कीदृशमस्ति तद् वयं न जानीमः तर्हि सङ्गणकम् एकं यन्त्रम् एतत् ज्ञानमस्ति सङ्गणकयन्त्रम् एवमेवम् अस्ति तस्य एतत् कार्यम् अस्ति तर्हि तद् अवबोध सङ्गणकयन्त्रे न पवर् पायिण्ट् वयं कर्तुं शक्नुमः यदि तस्य तद् साफ्ट्वेर् आदाय यदा अनुप्रयोगं कुर्मः तर्हि पूर्व अवबोध आधारेण पूर्वज्ञानाधारेण अवबोधाधारेण अनुप्रयोगं कर्तुं शक्नुमः यदा अनुप्रयोगं कुर्मः तदाधारेण तद्विषयकविश्लेषणं कर्तुं शक्नुमः गुणदोषान् तद्विषयक विश्लेषणमपि कर्तुं शक्नुमः तद् विश्लेषणस्य संश्लेषणं कर्तुं शक्नुमः ततः परम् उचितानुचितं तत्र मूल्याङ्कनमपि कर्तुं शक्नुमः प्रायः विद्यालये अधुना यत् प्रवर्तमानमस्ति शिक्षणं विशिष्य संस्कृतभाषाशिक्षणे अथवा संस्कृतशास्त्रशिक्षणे ज्ञानस्तरे अथवा क्वचित् अवबोधस्तरे अस्ति अनुप्रयोगविश्लेषणं संश्लेषणं न दृश्यते तर्हि ततः अपि ऊर्ध्वम् अस्माभिः गन्तव्यम् तर्हि बेन्जामिन् ब्लूम् महोदय विषये वर्णनम् अस्ति तदहम् अधुना न ब्रवीमि बेन्जामिन् ब्लूम् महोदय किं वदति पश्यन्तु अत्र आदौ तस्य एवम् आसीत् प्रथमं बालकः ज्ञानम् अर्जयति किञ्चित् ततः परम् अवबोधं करोति अर्थात् इतोपि सम्यक् जानाति ततः परं तस्य अप्लिकेशन् अनुप्रयोगं करोति ततः परं विश्लेषणं कर्तुं प्रभवति ततः परं संश्लेषणं करोति मूल्याङ्कनं करोति तर्हि अत्र षड् स्तराः दत्ताः अर्थात् सञ्जानात्मकपक्षस्य लेवल्स् आफ् लर्निङ्ग् लेवल्स् आफ् अधिगमस्तरा आदौ ज्ञानं भवति अवबोधः भवति ततः ऊर्ध्वम् अनुप्रयोगः भवति ततः इतोपि प्रयत्नं करोति चेत् विश्लेषणं कर्तुं प्रभवति संश्लेषणं कर्तुं भवति मूल्याङ्कनं कर्तुं प्रभवति तर्हि यदा स उपरि गच्छति तदानीमेव स क्रियेशन् कर्तुं प्रभवति मूल्याङ्कनम् इति तस्य परिवर्तनं रूपमस्ति क्रियेशन् अग्रे गत्वा तर्हि प्रथमं सोपानम् अस्ति अथवा प्रथमस्तरम् अस्ति चिन्तनस्तरे ज्ञानम् एतत् निम्नस्तरसोपानम् एतत् बेसिक् प्राथमिकम् तर्हि अन्तिमं सोपानम् अस्ति अथवा शिष्टं सोपानम् अस्ति मूल्याङ्कनम् उच्चतमं सोपानम् अत्र पश्यन्तु ब्लूम् महोदयेन प्रतिपादितं यत् निहितं तत् एतस्मिन् भागे अस्ति अस्मिन् भागे ततः परं तस्य यत् संशोधनं विहितं किञ्चित्
तत्र अत्र नामवाचक पदम अस्ति अत्र क्रियावाचक पदम कृतं क्रियापदम नॉलेज इत्यस्य रिमेम्बरिंग इति कृतं कॉम्प्रिहेंशन इत्यस्य अंडरस्टैंडिंग इति कृतं एप्लीकेशन इत्यस्य अप्लाइंग इति कृतं एनालिसिस इत्यस्य एनालाइजिंग इति कृतं अधुना अत्र पश्यतु आदौ एवम् आसीत् एनालिसिस सिंथेसिस इवैल्युएशन एतत् परिवर्ते इवैल्युएशन उपरि आनीतम् इवैल्युएटिंग सिंथेसिस इति पदं परित्यज्य अथवा परिवर्त्य क्रिएटिंग इति अधनीतम् तर्हि अधुना परिवर्तितं रूपमस्ति अस्य यथा मया दर्शितं खलु एतत् क्रिएटिंग अधः आगच्छति इवैल्युएटिंग उपरि गच्छति अधुना एकैकं पदम् अहं स्पष्टीकरोमि ज्ञानं स्मरणं वा बेंजामिन ब्लूम मते ज्ञानम् इति वर्णितम् आसीत् अधुना तत् परिवर्तितं रूपं अंडरस्टैंडिंग अथवा यदस्ति अंडरस्टैंडिंग ज्ञानम् इत्यस्य अधुना रिमेम्बरिंग इति कृतं स्मरणम् इति तर्हि अस्य किं तात्पर्यं पदं तु वयं जानीमहे परन्तु अस्य तात्पर्यं किं किमत्र निहितमस्ति तर्हि अत्र पश्यन्तु सूचनानां विषयाणां निरीक्षणं पुनःस्मरणं तिथीनां स्थानानां घटनानां च परिज्ञानं प्रमुखविषयाणां ज्ञानं विषयपाण्डित्यं च तर्हि विषयपाण्डित्यं नास्ति सामान्यविषयज्ञानम् इति वक्तुं शक्नुमः कापि सूचना भवति यथा मया उक्तं दशरथस्य पुत्रः रामः अयोध्या राजा रामः अथवा भारतस्य स्वातन्त्र्यदिनं पञ्चदश तर्हि तिथीनां स्थानानां दिल्ली इति भारतस्य राजधानी काचित् घटना अस्ति तर्हि यथा स्वातन्त्र्यदिनस्य काचित् घटना अथवा एवं भव्यघटना यथा फनी इति घटना आसीत् तर्हि एवं तिथीनां स्थानानां घटनानां परिज्ञानं सामान्यरूपेण तर्हि एतत् स्मरणम् इति वक्तुं शक्नोमि रिमेम्बरिङ्ग् यथा अत्र डेट् इत्यादिकं दत्तं खलु स्थानानां घटनानां तिथीनां ज्ञानं तर्हि यदा अध्यापकः अध्यापनात् प्राक् पाठ्ययोजनां लिखति अथवा पाठं पाठयितुं स सन्नह्यते तर्हि स किं करोति तर्हि एवं वाक्यं लिखित्वा एवं क्रियापदं प्रयुङ्क्ते मम अध्यापनात् परं मम शिक्षणात् परं छात्रा इमं विषयं स्पष्टीकर्तुं प्रभवन्ति इति एकम् उद्देशं छात्रा अयोध्यायाः रामस्य प्रत्यस्मरणं कर्तुं शक्नुवन्ति छात्राः तिङन्तपदान् चयनं कर्तुं प्रभविष्यन्ति अत्र सुगन्तपदानि तिङन्तपदानि प्रत्यभिज्ञास्यन्ति एवं तत्र स उद्देशानि लिखन्ति लिखति वाक्यानि अध्यापनात् परं छात्रा तत् कर्तुं प्रभवन्ति तथा शिक्षणं स करोति अधुना एतत्तु अस्माभिः स्पष्टीकृतम् परन्तु अध्यापकः कक्षायां सक्रियाकलापः कथं कुर्यात् तर्हि ज्ञानं स्मरणं वा अथवा रिमेम्बरिङ्ग् बेस् अधिगमः जातः न वा तर्हि अत्र चित्रं दर्शितं तर्हि खाद्यपदार्थानां परिचयः कृतः अस्ति शाकाहारीवस्तूनां सूचीं निर्मान्तु अधुना छात्राः तु जानन्ति खाद्यपदार्थाः सन्ति परन्तु अत्र मिश्रिताः सन्ति पदार्थाः तर्हि शाकाहारी खाद्यपदार्थाः के सन्ति मांसाहारी खाद्यपदार्थाः के सन्ति पृथक् करोति द्वितीयमस्ति अवबोध अवगमनं कॉम्प्रिहेंशन तर्हि द्वितीयस्तरः भवति अधिगमस्य उन्नतस्तर पूर्वस्तरपेक्षया अत्र किं किं भवति सूचनायाः तथ्यानाम् अवगमनं या तिथिः अस्ति या घटना अस्ति तत् सम्यक् अवगच्छति का सा तिथिः भारतस्य स्वातन्त्र्यं नाम किं स्वातन्त्र्यं कथम् आगतम् अथवा अयोध्याया राजा दशरथः कः स कीदृशः राजा आसीत् तस्य भार्याः का आसन् तस्य पुत्रः के तत्र का घटना सञ्जाता तर्हि तत् सम्यक् अवगच्छति स तथ्यानां व्याख्यानं स व्याख्यानं कर्तुं प्रभवति तुलनां कर्तुं प्रभवति रामः अस्ति भरतः अस्ति लक्ष्मणः अपि अस्ति तत्र स तुलनां कर्तुं प्रभवति रामः कीदृशः लक्ष्मणः कीदृशः
यदि अवबोध सम्यक् भवति रामायण पाठं पाठयति अध्यापकं यदि अवबोध स्तरे से गच्छति तर्हि अहं तुलना कर्तुं प्रभवति तर्हि अध्यापकः अवबोध स्तरं प्राप्तुं तर्हि उद्देशानि यदा लिखति पाठ पाठना प्राक् तर्हि तदानीं सः लिखति क्रियापदानां अथवा अव्ययपदानां वर्गीकरणं करिष्यति अथवा सुबन्तानां तिङन्तानां वर्गीकरणं करिष्यति अथवा कस्यचित् जनस्य पञ्चभिः वाक्यैः वर्णनं करिष्यति अथवा पृथक्करणम् इमानि तिङन्तपदानि इमानि कृदन्त पदानि इति पृथक् करिष्यति विद्यमानस्य विषयस्य पञ्चभिः वाक्ये संक्षिप्तीकरणं करिष्यति अथवा विद्यमानस्य पाठस्य अथवा प्रसङ्गस्य अनुच्छेदस्य मातृभाषया तत्र भाषान्तरणं करिष्यति अर्थात् चर्चां करिष्यति एवं तत्र उद्देशानि सः लिखति एकम् अत्र एक्टिविटि दद्मः क्रियाकलापः अधुना अत्र पश्यन्तु एतत् चित्रमस्ति चित्रं दर्शयति अध्यापकः अधुना चित्रं दृष्ट्वा कथाकथनं कुर्वन्ति तर्हि अयं विषयः पूर्वज्ञातस्य पूर्वपाठितस्य तर्हि चित्रं दृष्ट्वा यदि ते अवगच्छन्ति चित्रं किं सूचयति यदि स सम्यक् अवबोधः नास्ति तर्हि केवलम् एतत् वदति अस्ति अस्ति अत्र पञ्च षड् जनाः सन्ति एकैकम् अवयवम् अथवा अङ्गं हस्ते गृह्णन्ति सूचयति परन्तु वस्तुतः चित्रं तत् सूचयति वा अत्र किमपि निहितं प्रच्छन्नं किमपि तत्त्वमस्ति काचित् शिक्षा अस्ति काचित् कथा अस्ति तर्हि कथाकथनं स एव कर्तुं प्रभवति यस्य अवबोधः सम्यक् जातः अनुप्रयोगः अधुना अधिगमस्य एकः स्तरः वर्धितः तर्हि यद् ज्ञानं सामान्यरूपेण अस्माभिः स्मृतं तद् ज्ञानम् इतोपि अवबोधः जातः तस्य सम्यक् बोधः जातः ततः परं तत् सम्यक् जातस्य ज्ञानस्य दैनन्दिनव्यवहारे भिन्नभिन्नप्रसङ्गे अनुप्रयोगं कथं वयं कर्तुं शक्नुमः तर्हि अनुप्रयोगक्षमता इति अप्लिकेशन् तर्हि तथ्यानां सूचनानाम् उपयोगः अधुना यथा उपकरणानि सन्ति अथवा काचित् सूचना अस्ति अथवा यथा अहं पाठयामि एतस्य सूचनानाम् अथवा एतस्य ज्ञानस्य उपयोगः कथं पाठ्ययोजनायां कर्तुं शक्नुमः तर्हि अप्लिकेशन् तदानीमेव भवति यदा अवबोधः सम्यक् जायते तर्हि सम्प्रति अवबोधः सम्यक् भवति चेत् नूतनसन्दर्भे भिन्न परिस्थितौ तस्य प्रयोगः उपयोगः विनियोगः कर्तुं प्रभवति यथा अत्र पूर्वं किमपि ज्ञानम् अर्जितं किमपि कौशलम् अर्जितम् अधुना तस्य उपयोगः क्रियते तर्हि एतद् उद्देशलेखनावसरे इमानि क्रियापदानि सप्रयुङ्क्ते सामान्यकरणं करणं संशोधनं करिष्यन्ति प्रयोगं करिष्यन्ति अथवा विद्यमानस्य ज्ञानस्य प्रयोगं करिष्यन्ति तिङन्तपदानां कृदन्तपदानां सारणीं करिष्यति वाक्यानि पदानां वाक्ये प्रयोगं कृत्वा प्रदर्शनं करिष्यति क्वचित् वाक्येषु दोषाः भवन्ति चेत् संशोधनं करिष्यन्ति इदं पदम् अशुद्धमस्ति एवं भवति अधुना क्रियाकलापरूपेण फार् एक्साम्पल् छात्रा लोलां जानन्ति तर्हि अधुना अध्यापकः किं करोति गृहे विद्यमानं व्यर्थकर्गजपत्राणां दोलानिर्माणं कुरुतः तर्हि अधुना छात्राः किं कुर्वन्ति गृहे समाचारपत्राणि अथवा वृत्तपत्राणि भवन्ति तानि आदाय दोलानिर्माणं करिष्यन्ति कथं करिष्यन्ति पूर्वज्ञानं भवति दोला नाम का दोलायाः स्वरूपं कथं भवति आधारः कथं भवति दोला कथं लम्बते तदर्थं कथं कथं तस्य रचना करणीया तर्हि पूर्वज्ञानं पूर्व अवबोधः सम्यक् भवति तर्हि तानि तानि वस्तूनि आधारः तस्य कर्तनं कृत्वा तथा स अनुप्रयोगं कर्तुं शक्नोति यदि पूर्वज्ञानं नास्ति अवबोधः नास्ति दोला इति न जानाति तर्हि दोलानिर्माणं तु सर्वथा असम्भवः ततः परमस्ति विश्लेषणम्
चतुर्थ स्तर अस्ति अत्य उन्नत स्तर अस्ति यतः पूर्व स्तरत्रय में दर्शित स्मरणम अवबोध अपि च अनुप्रयोग निम्न स्तर चिंतनम इति उक्तम कस्य अपेक्षया पूर्व उच्च स्तर चिंतन अपेक्षया निम्न स्तर चिंतनम प्रायः माध्यमिक स्तर पर्यन्तम् एतत् भवति अधिकतया उत्तर माध्यमिक आरभ्य विश्लेषण स्तरम् अधिकतया भवति क्वचित् मेधावी छात्राः भवन्ति चेत् माध्यमिक स्तरे अपि कर्तुं प्रभवन्ति प्रायः प्राथमिक स्तरे तु स्मरणम् अवबोध क्वचित् अनुप्रयोगः भवति अत्र विश्लेषणे संरचनाम् आकृतिं दृष्ट्वा घटकानाम् अवयवान् आयोजनम् अधुना भिन्नभिन्न आकृतौ पदार्थाः भवन्ति तान् पदार्थान् योजयित्वा एका आकृति निर्मीय यथा भारतदेशस्य चित्रम् अस्ति तत्र बहूनि राज्यानि सन्ति तत् राज्यानि पृथक् कृत्वा यच्छन्ति अधुना योजयन्ति तर्हि आकृतिं दृष्ट्वा अधुना घटकानाम् अवयवानां राज्यानां तत्र योजनं कुर्वन्ति तर्हि अधुना विश्लेषणं जातं तदाधारेण अधुना योजनं सः करोति अत्र अन्तर्निहितार्थावबोधनम् यदि किमपि शास्त्रीयवचनं भवति अथवा सूत्रं भवति तत्र अन्तर्निहितार्थं किम् अस्ति किम् उद्देश्य पतञ्जलि आचार्येण अथवा पतञ्जलिमुनिना एवम् उक्तम् अथवा सूत्रकारस्य आशयः कः इति अथवा ध्वन्यालोककारः अत्र किम् उद्देश्य एवं वृत्ते इति एतत् सर्वं सर्वम् अन्तर्निहितत्त्वार्थबोधनं तत्र विश्लेषणस्य करोति तर्हि यदा स उद्देश्यं लिखति अध्यापकः पाठपाठनात् प्राक् एवमेवम् उद्देश्यं विश्लेषणगणनं करिष्यन्ति तुलनां करिष्यन्ति प्रमाणीकरणं करिष्यन्ति परीक्षणं करिष्यन्ति सर्वेक्षणं करिष्यन्ति इति तत्र वाक्यानि भवन्ति अधुना यथा एकम् उदाहरणं ददामि कौटुम्बिकसम्बन्धं दर्शयत् कुटुम्बवृक्षचित्रं रचयितुम् अधुना विश्लेषणं कथमस्ति पश्यन्तु तत्र काचित् मातामही का कश्चन पितामहः पितामही भवति काचित् ततः मातामही मातामहः भवति तत्र मातामह्या साकं मातुः कः सम्बन्धः पितामहेन साकं पित्रा पितुः कः सम्बन्धः एतत् सर्वं यदा सः सम्यक् विश्लेषणं करोति तदानीं सः योजयितुम् अर्हति तर्हि यदि कुटुम्बवृक्षचित्रं यदा सः रचयति तत् सर्वं तस्य मनसि तस्य बुद्धिः तत् सर्वं जायते एनालिसिस् संश्लेषणम् अधुना संश्लेषणम् अथवा सर्जनम् इति वक्तुं शक्नोमि क्रियेशन् तर्हि अर्जितज्ञानेन नूतनसङ्कल्पना अस्माभिः किमपि अर्जितं नूतनं किमपि वयं कर्तुम् इच्छामः अधुना पश्यन्तु यत्किमपि वयं ज्ञानं समुपार्जितं तस्य यदि क्रियेटिव् मोड् मध्ये यदि सर्जनरूपेण वयं प्रयोगं न कुर्मः तर्हि तत् ज्ञानं भाराय कल्पते प्राप्तदर्थे सामान्यकरणं नानाक्षेत्रे सह ज्ञानस्य सम्बन्धः स्थापनम् अधुना उदाहरणरूपेण एकं ब्रवीमि व्याकरणशास्त्रे यथा गणकल्पना कृता अस्ति यथा सर्वादिगणः अथवा शिवादिगणः अथवा चादिगणः एवं बहवः गणाः सन्ति तत्र मोडर्न् मेथमेटिक्स् मध्ये अथवा सेट् थियरि अस्ति तत्रापि गणः भवति तर्हि सूत्रकारेण तत्र गणकल्पना कृता पुनः अवान्तरगणः तत्र अवान्तरगणे पुनः गणसूत्राणि तर्हि तस्मिन् काले अपि गणकल्पना आसीत् गणकल्पनया कार्यम् अनायासेन साधयन्ति स्म तादृशी गणकल्पना मोडर्न् सेट् थियरि मध्ये अपि आगता अस्ति तर्हि एवं तत्र विद्यमानं गणकल्पना अथवा गणचिन्तनम् अधुना यद् आधुनिककाले आधुनिककाले आगतमस्ति तस्य एवं भिन्नभिन्नक्षेत्रे विद्यमानस्य पूर्वविद्यमानस्य ज्ञानस्य अन्यत्र सम्बन्धस्थापनम् एतद् क्रियेटिव् फार्म् मध्ये आगच्छति एकम् उदाहरणम् अन्यत् ददामि स्टीव् जाब् इति नाम विश्रुतमेव तस्य
एप्पल कंपनी अस्ति एप्पल इति कंपनी अस्ति अधुना स दिवंगतः स स्वीय आत्मकथां श्रावयति यदा स विश्वविद्यालये गतः तत्र तस्य शिक्षणं तत्र विद्यमानं अध्यापनं न अरोचत स विद्यालयं विश्वविद्यालयं त्यक्तवान् पुनः यत्र कैलियोग्राफी अर्थात लेखनकला कथं भवति तत्र स गतवान् लेखनकलां स अर्जितवान् ततः परं लेखनकलां समुपाद अर्जयित्वा तस्य विनियोगः सङ्गणकयन्त्रे सुन्दराणि अक्षराणि सुन्दर तत्र विंडोज निर्माणं तेन कृतं तर्हि अर्जितं क्वचित् वर्ड्स् विभागे अर्ट् स्ट्रीम् मध्ये प्रयुक्तं मॉडर्न कंप्यूटिंग साइंस मध्ये तर्हि एवं रीत्या सर्जनम् अतीव उपकारि भवति अधुना लक्षशः कोटिशः जनाः तस्य प्रयोगं कुर्वन्ति इवन् माइक्रोसॉफ्ट विंडोज अपि स्टीव जॉब महोदयेन निर्मितं तत् कैलियोग्राफ आधारेण निर्मितं प्राथमिक विंडोज आसीत् अथवा प्राथमिक तत् संकल्पना आसीत् तत् आधारीकृत्य चौर्यं कृत्वा एतत् निर्मितम् इति श्रूयते तर्हि अत्र जगति तले यत्किमपि सर्जनं भवति तर्हि अर्जितज्ञानेन अति उन्नतबौद्धिकस्य तु एतत् सर्वं भवितुम् अर्हति अत्र क्रियापदानि अध्यापकः किं प्रयुङ्क्ते छात्राः सम्यक् रचयितुं प्रभवन्ति योजयितुं प्रभवन्ति प्रबन्धनं कर्तुं प्रभवन्ति नूतनं सर्जनं कर्तुं प्रभवन्ति इति एवं स लिखति तर्हि अधुना पश्यन्तु फलमधुना दृश्यते प्राथमिकस्तरे यत् सामान्यम् अर्जितम् आसीत् ज्ञानं उत्तरोत्तरवृद्धिं गत्वा अन्ततो कृत्वा किमपि नूतनं तत्र सर्जनं भवति एतदेव अधुना क्रियाकलापरूपेण यथा भाषा अध्यापनं भवति तर्हि मधुनामर्थकोकिल इति विषयम् अधिकृत्य निबन्धम् एकं लिखितम् अधुना सर्वत्र भिन्न विषयः अस्ति मधुनामर्थकोकिल तर्हि ऐदं प्राथम्येन कश्चन शृणोति मधुनामर्थकोकिल इति तस्य प्रतिभा अस्ति नेत्रमास ज्ञातः मधुमास ज्ञातः तत्र कोकिल भवति सम्मत्तः भवति स कूजनं करोति तर्हि स लिखितं प्रभवति क्रियासिद्धि सत्वे भवति महतामुपकरणे इति चरणमादय समस्यापूर्तिं कुरुतः तर्हि अत्रापि तस्य साहित्यं ये अधीते तस्य अत्र पाठवं दृश्यते तर्हि एतत् सर्जनम् अस्ति अथवा क्रियेशन् अस्ति कोरोना महामारी प्रसङ्गे महानगरतः जनानां पलायनचित्रं चित्रयतु यदि महानगरेषु यथा पलायनं महानगरेभ्य पलायनं यज्जातं कोरोना महामारी प्रसङ्गे तस्य चित्रम् अत्यन्तं कारुणिकं भवति तर्हि यः सम्यक् चिन्तयति यस्य बुद्धौ कल्पनाशक्तिः समीचीना भवति स चित्रं रचयितुं प्रभवति पत्रिकायाः मुखपृष्ठं रचयति यदि मेग्ज़िन् भवति अथवा पुस्तकं भवति तस्य मुखपृष्ठं केवलं न आयाति तदापि सर्जनम् अपेक्षितम् मूल्याङ्कनं प्राप्ततथ्यानां सूचनानां तुलना साम्यवैषम्य विवरणं सिद्धान्तानां प्रस्तुतेश्च मूल्याङ्कनम् एतत् सर्वं बहु विस्तरेण वक्तव्यम् अस्ति विषयनिष्ठतायाः मान्यता एव मुख्यक्रियापदानि अध्यापकः किं करोति मूल्याङ्कननिमित्तं छात्रा निश्चयीकुर्वन्ति छात्रा मूल्याङ्कनं करिष्यन्ति छात्रा उपसंहरणं करिष्यन्ति छात्रा निदानं करिष्यन्ति छात्राः समुचितपदानां चयनं करिष्यन्ति अथवा दोषाणां चयनं करिष्यन्ति छात्रा तत्र गुणधर्मान् अनुसृत्य स्तरीकरणं करिष्यन्ति छात्रा अनुसन्धानं करिष्यन्ति इति तत्र उद्देशानि मिलित्य अध्यापनं करिष्यति तदनुगुणं फलमपि प्राप्नोति अधुना एकम् एक्टिविटि अस्ति क्रियाकलापं संस्कृतशिक्षणे कृते प्रयत्ने साफल्यं नैव दृश्यते कारणानि विमृश्य परिहार उपायान् लिखतु अधुना मूल्याङ्कनं कथं भवितुमर्हति पश्यन्तु संस्कृतशिक्षणे कृते प्रयत्ने तत्र बहुभ्यः वर्षेभ्यः बहवः अध्यापकाः पाठयन्तः सन्ति परन्तु साफल्यं तादृशं नास्ति तर्हि अत्र किं कारणं कानि कारणानि सन्ति विमृश्य परिहार उपायान् लिखतु तर्हि अधुना सम्यक् मूल्याङ्कनं करिष्यति यदि स सम्यक् जानाति आदितः अन्तं यावत् अत्र ज्ञानं बोधः अथवा अवबोधः प्रयोगः विश्लेषणं संश्लेषणं मूल्याङ्कनं निमित्तं
यदा उद्देशानि स लिखति पाठयोजनानिमित्तमथवा पाठपाठनात् प्राक् तदर्थं क्रियापदानि अत्र दत्तानि सन्ति उदाहरणरूपेण स्पष्टीकरणं ज्ञान ज्ञानस्तरनिमित्तम् अत्र क्रियापदानि सन्ति छात्राः पाठं पठित्वा प्रत्यास्मरणं करिष्यन्ति प्रत्यभिज्ञानं करिष्यन्ति छात्राः पाठपाठनात् परम् अन्वेषणं करिष्यन्ति छात्राः पाठपाठनात् परम् इमानि पदानि लिखिष्यन्ति छात्रा पाठपाठनात् परम् अवे पदानि कथयिष्यन्ति इति ज्ञानात्मक स्तरे तस्य ज्ञानं जातं न वा इति अवगन्तुम् इमानि उद्देशानि आदौ अध्यापकः लिखति अध्यापनं करोति ततः परं फलं पश्यति उद्देशानुगुणं फलानि प्राप्तानि न वा अथवा छात्रेषु अधिकं जातं न वा एवमेव बोधस्तरे अपि वर्गीकरणं वर्णनं समीक्षणं पृथक्करणं संक्षिप्तकरणं चर्चा भाषान्तरणम् इति क्रियापदानि सन्ति तर्हि एतत् सर्वं मया तत्र दर्शितम् इति अत्र चरितचर्वणं करोमि ब्लूम्स् टेक्सोनमी इति वर्ब सैकल् अस्ति तद् वर्ब वील् इत्यपि उच्यते अत्र पश्यन्तु लघु वर्तुलं यदस्ति तत्र रिमेम्बर् अण्डर्स्टाण्ड् अप्लै एनलैज् एवाल्युवेट् क्रियेट् इति तस्य षट् स्तरा अत्र वर्णिताः सन्ति तदर्थम् अपेक्षितः अत्र किं विद्यन्ते पश्यन्तु वर्ब अथवा क्रियापदानि ततः परं यदा इमानि क्रियापदानि अध्यापकः प्रयुङ्क्ते फलं किम् आयाति एवं फलम् आयाति ग्रीन् कलर् यदस्ति तत् लर्नर् यः अधिगन्तः अस्ति सः किं किं कर्तुं प्रभवति किं किं तस्मिन् परिवर्तनं जायते रिमेम्बर् लेवल् मध्ये किं जायते तदर्थं सः पूर्वश्रुतस्य दृष्टस्य अधुना कौशलेन विनियोजयति ततः परम् अत्र छात्रः स्वयं स्वीयस्वपदेन स्वीयबुद्ध्या स्वीयचिन्तनेन स्वीयप्रज्ञया तत् कर्तुम् अधुना अत्र कस्यापि साहाय्यं न स्वीकरोति स्वीयबुद्ध्या नूतनं किमपि करोति भिन्नभिन्नपरिस्थितौ कुत्रचित् सभायां क्वचित् कक्षायां क्वचित् अन्यपरिवेशे सः प्रकटीकरोति निःसङ्कोचं भाषते आत्मनं प्रदर्शयति ततः परं तस्य स्वभावो जायते धारासारेण सः वक्तुं प्रभवति तर्हि एवम् एकैकं कौशलं सः अर्जितुं प्रभवति तर्हि एवं रीत्या अयं विषयः अत्रैव अवसितः अस्ति अवसरं कल्पितवद्भ्यं धन्यवादं प्रकटयामि बहु शुभनं शुभनं सम्पन्नं आमामाम् तर्हि वस्तुतः आचार्याणां मुखारविन्दात् अस्माभिः अश्रुतपूर्वं भाषणं श्रुतम् अपि च कानि कानि कारणानि शिक्षणे उपकारकाणि भवन्ति केषां कारणानाम् उद्घाटनं पूर्वाचार्यैः कृतानि अर्वाचीन वैज्ञानिकैः वा शिक्षाशास्त्रविद्भिः कानि कानि कारणानि आविष्कृतानि सर्वाणि एकीकृत्य क्रोडीकृत्य बहु सुन्दरतया ग्राफिकल् स्टडि भवति अवबोधनाय सर्वश्रेष्ठा शैली यत्र ग्राफिकल् स्टडि भवति तत्र अवश्यं छात्राः झटित्येव तत्र विशन्ति विषये अतः वयं तावत् धन्यवादं दास्यामः किन्तु वयं कृतज्ञः आचार्याणां भाषणे इदानीम् अहम् अनुबन्धे लक्ष्मीधर पण्डा महोदयाः सन्ति धन्यवादार्पणम् उपस्थापयन्तु अनुसन्ति नमस्ते भाई व्यासश्री परिवार पक्षतः समायोजित व्याख्यानमाला कार्यक्रमेस्मिन् सभाध्यक्षं निर्वहन्तः राजन्ते तत्र अस्माकं परमाचार्यः गुरुवः आचार्यः श्रीमन्तः हरेकृष्णसत्पथिमहोदयः तेषाम् आशीर्वादं स्वीकृत्य तेषां मार्गदर्शनं स्वीकृत्य वयं प्रतिदिनम् अग्रेसरामः व्यासश्रीपरिवारः सर्वथा प्रतिदिनं प्रतिक्षणम् अग्रे वर्धतेतराम् अतः प्रसन्नेऽस्मिन् आचार्याणां चरणकमलयोः प्रणतिततिं विनिवेद्य तेषां कृते अस्माकम् आधमर्ण्यं प्रकटयामः आचार्याणां कृते पुनः पुनः कृतज्ञतां विनिवेदयामः अस्मिन् कार्यक्रमे ये सर्वथा स्वागतवचोभिः सर्वेभ्यः
स्वागतं कुर्वन्ति ते भवन्ति अस्माकम् आचार्यः आचार्यः प्रबोधचन्द्र मिश्र महोदयः वस्तुतः आसु कवयः इमे प्रतिक्षणं झटिति एव नूतनां कवितां विरचय्य सर्वान् आह्लादयन्ति अतः आचार्याणां श्रीमतां प्रमोदचन्द्र मिश्र महोदयानां कृते अपि अस्माकं कृतज्ञतां वयं विनिवेदयामः तत्र आधुनिकधारायां शिक्षा विषयिणी या व्याख्या अद्य प्रस्तुता अस्माकं तत्र मुख्यवक्तृरूपेण सभायां विराजन्ते अस्माकम् आचार्यः सदाशिवपरिसरस्य आचार्यः आचार्य देवदत्त सरोडे महोदयः वस्तुतः महान् बहु आनन्दम् अनुभवामः वयं भवताम् अभिभाषणेन वक्तव्येन वस्तुतः एतादृशं व्याख्यानं वस्तुतः अस्माकं कृते हिताय भवति उपकाराय भवति अतः प्रसङ्गेऽस्मिन् भवन्तः यथा संज्ञानात्मकपक्षे भावात्मकपक्षे मनोवैज्ञानिकपक्षे हेड् ह्याण्ड् हाट् इति एतेषां समन्वयनं कृत्वा यथा व्याख्यानं कृतवन्तः भवन्तः तदर्थं वयं सर्वे धन्यः अस्मिन् प्रसङ्गे भवतां कृतेपि वयं साधुवादं प्रकटयामः धन्यवादं कृतज्ञतां च कृतज्ञतावचनं च आविष्कुर्मः एतादृशः कार्यक्रमः वस्तुतः संयोजकानां निरन्तरप्रयासेन सर्वथा बहु कष्टेन एते बुधेश्वरषडङ्गिमहोदयाः आचार्यः साधयन्ति अस्माकं कृते अवसरं कल्पयन्ति विषयं श्रोतुम् अतः तेषां महानुभावानां कृते महानुभवानां चरणकमलेषु वयं धन्यवादं प्रणतिततिं च वितनुमः एतावत् एतादृशकार्यक्रमस्य सञ्चालकः भवन्ति अस्माकं ज्येष्ठः आचार्यः सोमनाथदासमहोदयः ते तु सर्वथा बहु सुन्दररीत्या सभां सञ्चालयन्ति अतः तेषां कृते परिवारपक्षस्य व्यासश्रीपरिवारपक्षतः वयं साधुवादं प्रकटयामः एतावत् समेपि आचार्यः श्रोतारः सुरसरस्वती सेवकः अत्र राजन्ते श्रोतारः छात्राः अनुसन्धातारः सन्ति सर्वेषां कृते पुनः एकवारं साधुवादं धन्यवादं कृतज्ञतावचनं च विनिवेद्य विरमामि विश्वरात् जय जगन्नाथ धन्यवादः सर्वेषाम् हरि ओम् अग्रे सारयन्तु सर् आचार्य अद्य तु श्रोतृरूपेण बहवः आचार्याः समागताः सन्ति राधामाधवदास महोदय आसन् इमे तु प्रशान्तमहला ये तु सन्ति रायगंज विश्वविद्यालये ते आसन् गङ्गाधर मेहर विश्वविद्यालये आसन् सुनील देवि प्रमुखाः सर्वे अद्य समुपस्थिताः आसन् सर्वेभ्यः धन्यवादं व्याहरामः हरियाणातः पूर्णचन्द्र महोदयः धनञ्जय बल्जमहोदय राजस्थानतः इति समागताः सन्तः मुरलीधर महोदयेभ्यः अपि धन्यवादभक्तिं व्याहरम् इदानीं शान्तिपाठस्य कालः समागतः अस्माकं निर्देशकाः आचार्याः उमाकान्तपुण्णा महोदयाः सन्ति अहम् अनुरुन्धे शान्तिपाठम् उपस्थापयन्तु पुण्डा सर् न सन्ति प्रायशः अस्तु वयं करिष्यामः ॐ द्यौ शान्तिरन्तरिक्षम् शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि ॐ शान्ति शान्ति शान्तिः ॐ सर्वे अन्म्यूट् कुर्वन्तु इत्युक्ते विश्वमङ्गलार्थमेव प्रार्थनां करिष्यामः
सर्वे हम एक बंदो सर्वे भवन संतो सर्वे भद्राणि पश्यन्तु आगामिनी भानुवासरे अस्माकं लक्ष्मीधर पंडा महोदय भक्तरूपेण समागमिष्यन्ति तेषां कारणात् पुनश्च शिक्षाशास्त्रं विरचित्य कानिचित् नवीनतथ्यानि श्रोष्यामः तदर्थं स्वागतम् अद्य धैर्यपूर्वकं यतो हि भवन्तः सर्वे उपस्थिताः सन्तः अस्य अभूतपूर्वभाषणं श्रुतवन्तः तदर्थं धन्यवादः नमो नमः शुभसन्ध्या।